नमः श्री यतिराजाय विवेकानंद सूरये सच्चित् सुख स्वरूपाय स्वामिने तापहारिणे। श्री गुरुभ्यो नमः। अद्य ह्यः यद् आरब्धमस्माभिः तदनुसृत्य अग्रे किञ्चित् वदामि। यतोहि अद्य ग्रन्थोऽपि उपसंहर्तव्यः अस्ति। अद्यतनेन पाठनेन मदीयः वाग्व्यापारः उपसंहर्तव्यः अस्ति। तस्मात् ग्रन्थस्यापि परिसमापनम् अपेक्षते। तस्मात् यथावकाशम् अहं किञ्चित् कालपर्यन्तम् इत्युक्ते पादोन अष्टवादनपर्यन्तं जैमिनीय ग्रन्थस्य परिचयं विधाय अनन्तरम् अर्थसंग्रहस्य अवशिष्टं भागम् उक्त्वा परिसमापयिष्यामि इति चिन्तयामि। तत्र ह्यः वयं व्याख्यानं कृत्वा किञ्चिदिव परिचयं दत्वा कुत्र आगताः इत्युक्ते स्मृतिपादे स्थिताः। स्मृतिपादे स्मृतीनां प्रामाण्यं निरूपितं, शिष्टाचारस्य प्रामाण्यं निरूपितं। तत्र तत्सम्बन्धिनः अन्ये केचन विषयाः चिन्तिताः। अनेके तत्र धर्मशास्त्रविषयाः वर्तन्ते। कस्यचित् देशे प्रसिद्धः उत्सवविशेषः देशान्तरीयाणां भवति वा इत्यादि विषयाः होलाकाधिकरणम् इत्यादिषु वर्तते। प्रसङ्गात् स्मृतीनां प्रामाण्यं यदा चिन्त्यते तदानीं व्याकरणस्मृतेरपि स्मृतित्वेन रूपेण प्रामाण्यं व्यवस्थापितं। तद् व्याकरणाधिकरणम् इत्युच्यते। तस्य विषये मया पूर्वमेव किञ्चित् भाषितं। वस्तुगत्या व्याकरणस्मृतेः प्रामाण्यं नाम किं भवति? सूत्रकारेण यत् उपदिष्टं यत्किञ्चित् विहितं वर्तते शब्दस्वरूप सिद्ध्यर्थं, शब्दसाधुत्वाय, तत् प्रमाणम् इत्यर्थः। यत्किञ्चित् अन्यदपि वैयाकरणैः पश्चात् कल्प्यते, युक्तिबलेन कल्प्यते, तस्मिन् अंशे अपि पूर्णं प्रामाण्यं दातव्यम् इति तु नास्ति इत्यपि निरूपितं। यथा स्फोटादिकं कल्प्यते, शब्दब्रह्मवादः इत्यादिकं कल्प्यते, तत्सर्वं व्याकरणशास्त्रस्य मुख्यं प्रमेयं नास्ति। यतोहि व्याकरणशास्त्रम् इत्येतत् वेदाङ्गं किमर्थं प्रवृत्तं वर्तते? शब्दसाधुत्वाय इति वक्तव्यं, शब्दसाधुत्वनिरूपणाय इति वक्तव्यं। तत्र शब्दसाधुत्वनिरूपणाय यानि विधानानि अपेक्ष्यन्ते तानि विधानानि अष्टाध्याय्याम् उपलभ्यन्ते। तत्र इदानीं शब्दस्फोटवादः नाङ्गीकृतः इति कृत्वा शब्दसाधुत्वसिद्ध्यर्थं ये नियमाः भगवता पाणिनिना कृताः ते अन्यथा भवन्ति इति तु नास्ति। तस्मात् तत्र यत्किञ्चित् अतिरिक्तं युक्त्या कल्प्यते अथवा प्रमाणान्तरेण कल्प्यते तत्सर्वं व्याकरणशास्त्रस्य मुख्यं प्रमेयम् इति नास्ति। तस्मात् तदंशे यदि प्रबलयुक्त्यन्तरेण वा श्रुत्यन्तरेण वा विरोधो भवति तदुपेक्षितुं शक्यते। तत्र स्मृतित्वेन रूपेण प्रामाण्यं नास्ति। एवञ्च स्मृतित्वेन रूपेण प्रामाण्यं निरूपणमपि शब्दसाधुत्वविषये यत् व्याकरणशास्त्रेण उपदिष्टं तत्र इत्यवगन्तव्यम्। इदञ्च सर्वेषां शास्त्राणाम् अध्ययनकाले अस्माभिः स्मर्तव्यम्। तस्य शास्त्रस्य अपूर्वं किञ्चित् स्थलं वर्तते, प्रतिपाद्यं किञ्चित् अस्ति। तस्मिन् विषये ते शास्त्रज्ञाः अभियुक्ताः भवन्ति। तदन्यस्मिन् विषयेपि ते किञ्चित् व्यापारं कुर्वन्ति यद्यपि तत्र तु ते पूर्णतया अभियुक्ताः इति नास्ति। तत्र प्रबलयुक्त्यन्तरविरोधे
तैः सह संवादं कृत्वा यदि खण्डनीयं तर्हि खण्डयितुं शक्यते। तत् कश्चित् अंशः तत्र खण्ड्यते इत्येतावन्मात्रेण तत् शास्त्रं सर्वात्मना उपेक्ष्यं भवति इति तु नास्ति। यथा न्यायशास्त्रविषये, वैशेषिकविषये, सांख्यविषये, योगविषये सर्वत्र विमर्शः क्रियते वेदान्तिभिः, परैश्च परस्परं विमर्शः क्रियते। एतावता तत् शास्त्रं सर्वात्मना पुरुषार्थसम्बन्धि नास्ति, अनुपयोगी भवति इति तु न आयाति। प्रत्येकम् अपि शास्त्रस्य कश्चन अपूर्वो विषयः, अपूर्वं स्थानं वर्तते। तस्मिन् विषये ते शास्त्रकाराः अभियुक्ताः भवन्ति इति रीत्या, इत्युक्ते यदत्र व्याकरणाधिकरणे व्युत्पादितं तदत्र अन्यत्रापि आलोचनीयम् अस्माभिः इति केवलं सूचयितुम् इच्छामि। ततः परं लोकवेदाधिकरणम् इति किञ्चित् अधिकरणमस्ति। तत्र लौकिकानां शब्दानां वैदिकानां शब्दानां च भेदो वा अभेदो वा इति विचारः कृतः। लौकिकेषु शब्देषु ये नियमाः तदपेक्षया अन्ये नियमाः वैदिकेषु शब्देषु वर्तते इति कृत्वा ते शब्दाः लौकिकाः शब्दाः न भवन्ति इति पूर्वपक्षं विधाय तथा नास्ति। अर्थैक्ये सति केषाञ्चित् धर्माणां वैलक्षण्येपि इत्युक्ते वैदिकेषु शब्देषु स्वराः विद्यन्ते, लौकिकेषु नियतस्वरो नास्ति इत्यादि अनेके अंशाः यद्यपि भिद्यन्ते तथापि अर्थभेदाभावे शब्दस्यापि ऐक्यमेव वक्तव्यं, शब्दानां भेदो नास्ति इत्येतत् लोकवेदाधिकरणे विस्तरेण निरूपितमस्ति। ये एव लौकिकाः शब्दाः त एव वैदिकाः अपि इति। तत् निरूपणस्य प्रयोजनं किमित्युक्ते यदि वैदिकाः शब्दाः अन्ये एव भवन्ति न तु लोके प्रयुज्यमानाः, इत्युक्ते एकस्यामेव भाषायां संस्कृतशब्दानामेव विषये उच्यते, लोके अस्माभिः इदानीं प्रयुज्यमानाः ये संस्कृतशब्दाः तदपेक्षया भिन्ना एव वैदिकाः शब्दाः, तर्हि यद्येवं स्यात् तर्हि लोके अस्माभिः क्रियमाणः शक्तिग्रहः वेदार्थनिरूपणे नोपयुज्येत। लोके गृह्यमाणा शक्तिः वेदार्थनिरूपणे नोपयुज्येत इति अनिष्टम् आपद्यते। तस्मात् य एव लौकिकाः शब्दाः त एव वैदिकाः अपि इत्येतत् तत्र समर्थितम्। अनन्तरम् आकृत्यधिकरणम् इति वर्तते। आकृतिर्नाम जातिः। आकृतिं जातिमेव आकृतिं प्राहुः व्यक्तिराक्रियते यया इति श्लोकवार्तिकम्। तत्र आकृत्यधिकरणे जातौ शक्तिः इत्येतादृशविषये निरूपणं कृतम्। एवमेव एतावता तृतीयपादः समाप्तः। अनन्तरं चतुर्थे पादे नामधेयप्रामाण्यं निरूप्यते। नामधेयप्रामाण्यं नाम नामधेयानां कथम् उपयोगः, तत्र नामधेये किं निमित्तं वर्तते। इदानीम् अस्माभिः अर्थसङ्ग्रहे पठितं किल, चत्वारि निमित्तानि भवन्ति। एतत् सर्वं तत्र चतुर्थे पादे, प्रथमाध्याये चतुर्थे पादे निरूप्यते। तत्र अनेकानि स्थलानि परीक्षितानि नामधेयानां निमित्तविषये। तत् परिसमाप्य तत्र इदमेकम् अवधेयं, यत्किञ्चित् कर्मसम्बन्धि प्रमेयं निरूपयितुं प्रवृत्तमप्यधिकरणं तावदेव निरूपयति इति तु न। तत् कर्मसम्बन्धिविषये कञ्चन निर्णयं करोति धर्मशास्त्रविषये, तेन सह किञ्चित् वाक्यन्यायं च व्युत्पादयति इति तु अवगन्तव्यम्। तत्तु इदानीं विस्तरेण मया प्रतिपादयितुं न शक्यते अवकाशाभावात्। एवमेव अग्रे केषाञ्चित् शब्दानां यौगिकत्वं वा रूढत्वं वा इत्यादि विचारः कृतः। तत्र अन्ते तत्सिद्धिपेटिका इति कश्चन प्रधानः भागः वर्तते। तस्मिन् भागे गौणीवृत्तिः, गौणीवृत्तेः निमित्तानि कानि इत्यस्मिन् विषये तत्सिद्धिजातिसारूप्य भूमलिङ्गसमवायात् इत्येकं सूत्रं, तस्य सूत्रस्य विभज्य व्याख्यानं कृतम्। अनेकानि निमित्तानि तत्र परीक्षितानि। तेषां निमित्तानां कुत्र उपयोगः इत्युक्ते अर्थवादवाक्यघटकेषु पदेषु गौण्या यदा अर्थबोधनं अर्थोपस्थापनं कर्तव्यं, तत्र गौणीवृत्तिः कथं प्रवर्तते इत्यस्मिन् विषये गौणीवृत्तेः शब्दवृत्तेः व्यवस्थापनं कृतम्। एतावता अस्माकं अनन्तरं वाक्यशेषाधिकरणं सामर्थ्याधिकरणम् इत्याधिकरणद्वयं। तावता प्रथमाध्यायः समाप्तः, प्रमाणाध्यायः समाप्तो भवति। एतदनन्तरं द्वितीयाध्यायः। प्रथमाध्यायस्तु प्रमाणाध्यायः, द्वितीयाध्याये कर्मभेदश्चिन्त्यते इति। तत्र एवं क्रमः वर्तते, प्रथमाध्यायः प्रमाणाध्यायः, द्वितीयाध्याये कर्मभेदः, तृतीयाध्याये अंगांगिभावः, चतुर्थाध्याये प्रयोज्यप्रयोजकभावः, पंचमाध्याये क्रमः, षष्ठाध्याये अधिकारः।
एवं षण्णामध्यायानां क्रमः प्रमेयम् एवं वर्तते। इदं सर्वं वस्तुगत्या कर्मानुष्ठानाय अपेक्षते। प्रथमतः कर्म विधायकानि वाक्यानि कानि इत्येवं धर्मे प्रमाणं किं, धर्मविचारशास्त्रे अस्मिन् प्रथमतः किं कर्तव्यं, धर्मे प्रमाणानि कानि इत्येतत् विचारणीयं। स एव प्रथमाध्यायः प्रमाणाध्यायः। अनन्तरं धर्मस्वरूपम् उत्पत्तिविधिः, धर्मस्वरूपबोधको विधिः उत्पत्तिविधिः, कर्मस्वरूपबोधको विधिः, तादृश उत्पत्तिविधेरेव निरूपणं द्वितीयाध्याये क्रियते। तत्सम्बन्धितया मया उक्तम् उत्पत्तिविधि सहकारी भूतानि षट् प्रमाणानि, शब्दान्तरम्, अभ्यासः, संज्ञा, संख्या इत्यादीनि कर्मभेदे प्रमाणानि यानि भवन्ति तानि निरूप्यन्ते। तत्र तैः प्रमाणैः प्रमितं यत् कर्मस्वरूपं, भेदेन ज्ञातं यत् कर्मस्वरूपं तद्दृष्ट्वा अत्र कर्मविधयः ज्ञातव्याः इति। तत्सन्दर्भे अनेकविधाः कर्मविधयः निरूप्यन्ते। विधीनां वैविध्यं वर्तते। तत्र किञ्चित् मया उक्तं, मध्ये प्रसङ्गात् उक्तम्। अन्येपि अनेके विधिप्रभेदाः अस्माभिः चिन्तयितुं शक्यन्ते। प्रसङ्गात् मया अनेके विभागाः उक्ताः। सामान्यविधिः, विशेषविधिः इति कश्चन विभागः, सामान्यशास्त्रं विशेषशास्त्रम् इति पठितम् अस्माभिः। उत्पत्तिविधिः, विनियोगविधिः, अधिकारविधिः, प्रयोगविधिः इति कश्चन विभागः तत्र ग्रन्थे एव दर्शितः। फलाय गुणविधिः इति कश्चन विभागः अस्ति इत्युक्तं। दध्नेन्द्रियकामस्य जुहुयात् इत्यत्र गुणकामविधिः इत्यपि तस्य व्यवहारः अस्ति। सगुणकर्मोत्पत्तिवाक्यम् इत्यपि तत्र व्यवहारः अस्ति। शब्दभेद एव, एकमेव विधिवाक्यम् अनेकैः शब्दैः उच्यते। एवम् अनेके विधिप्रकाराः। क्रत्वर्थविधिः, पुरुषार्थविधिः इति कश्चन विभागः। क्रत्वर्थः इत्युक्ते यस्य अनुष्ठानेन क्रतोः साद्गुण्यं भवति तादृशं किञ्चित् विधीयते इत्युक्ते क्रत्वर्थविधिः इत्युच्यते। क्रतुसम्बन्धं विना यत्किञ्चित् पुरुषस्य अभ्युदयाय विधीयते तत् पुरुषार्थविधिः इत्युच्यते। इदं सामान्यलक्षणम्। अत्र परिष्कारादिकं विशिष्य कर्तव्यमस्ति अस्माभिः, केवलं सामान्यतः उच्यते मया। प्रतिप्रसवविधिः इति कश्चन विधिरस्ति। प्रतिप्रसवः इति इदं व्याकरणसूत्रेष्वपि प्रसिद्धं। सामान्यतः किञ्चित् विधाय मध्ये केनचित् शास्त्रान्तरेण तत्र एकांशस्य अपवादे जाते तत्रैव पुनः एकदेशस्य पुनःस्वीकाराय प्रतिप्रसवः विधीयते। शास्त्रान्तरेण प्राप्तस्य मध्ये शास्त्रान्तरेण अपोदितस्य पुनःस्वीकार पुनःसङ्ग्राहको विधिः प्रतिप्रसवविधिः इत्युच्यते। तादृश प्रतिप्रसवविधयः अनेके सन्ति। अनन्तरम् अभ्युनुज्ञाविधिः इति कश्चन विधिरस्ति। अभ्युनुज्ञाविधिः इदं कैश्चित् श्रुतं स्यात्, कैश्चित् न श्रुतं स्यात्, अतः मया उच्यते अभ्युनुज्ञाविधिः इति। अभ्युनुज्ञा नाम किं भवति? अनुमतिः। शब्दस्य अर्थः अनुमतिः इति। अभ्युनुज्ञाविधिः इत्यनेन किमुच्यते? कदाचित् किञ्चित् निषेधः कृतः, इदं न कर्तव्यमिति। अनन्तरं स्थलविशेषे कर्तुं शक्यते इत्युच्यते। इदम् अभ्युनुज्ञाविधिवाक्यम् इति। उदाहरणार्थं प्राणसङ्कटे अनृतं वदेत् इत्युच्यते। प्राणसङ्कटे जाते अनृतं वदेत् इत्युक्ते प्राणभयं, प्राणा एव गच्छन्ति सत्यं यदि उच्यते तादृशसन्दर्भे अनृतं वक्तुं शक्यते इति अनृतकथनं विधीयते। वस्तुगत्या किं भवति? अनृतवचनं न कर्तव्यमिति निषिद्धं। निषिद्धस्याप्यनृतकथनस्य स्थलविशेषे कर्तुं शक्यते इति विधानं भवति। इदम् अभ्युनुज्ञाविधिः इत्युच्यते। अनेन अभ्युनुज्ञाविधिना किं क्रियते इत्युक्ते पुरुषो न प्रवर्त्यते। वस्तुगत्या प्रवर्तना नास्ति अत्र। यतोहि कथनार्थं स्वयमेव सः प्रवृत्तः। कदाचित् आस्तिकत्वात् किं भवति? निषेधशास्त्रम् अनुस्मृत्य अनृतं न वक्तव्यम् इत्येवं निवर्तमानो भवति। अनृतकथने सति प्रत्यवायो भवति इत्येवं प्रत्यवायम् अनुसन्धाय अनृतकथनात् निवर्तमानं पुरुषं बोधयति अनृतं वदेत् इति। अनृतं वदेत् इति कथनस्य कः आशयः? निषेधेन यत् पापम् उन्नीयते तत् पापम् अस्मिन् सन्दर्भे न भवति इति अभिप्रायः ज्ञायते। एवञ्च निषेधबलात् उल्लिख्यमानं यत् पापं तदनुसन्धाय अनृतवदनात् निवर्तमानं पुरुषं पुनः प्रवर्तयितुं
अभ्युनुज्ञाविधिः उपयुज्यते। एवं विधाः अनेके विधयः सन्ति। तत्र इदं सर्वं परीक्ष्य ज्ञातव्यम्। अभ्युनुज्ञाविधिर्वा प्रवर्तकं वाक्यं वा सर्वम् अस्माभिः परीक्षणीयम् इति अस्माकं तत्र भारो वर्तते। न्यायेन परीक्षणीयं कीदृशोऽयं विधिः इति। तत्र अभ्युनुज्ञाविधिस्थले तद् आचरणेन किमपि पुण्यं नास्ति, पापं न भवति तावदेव। तद्बोधनार्थं कश्चन विधिः। एतादृशाः अनेके विधयः सन्ति। नित्यविधिः काम्यविधिः इत्यादि विभागस्तु मया पूर्वमेव उक्ताः। काम्यविधिषु सर्वत्र तत्सम्बन्धितया किञ्चित् काम्यं फलम् उल्लिख्यते। यदि काम्यं फलं न उल्लिख्यते तर्हि सः नित्यविधिः इति निर्णयितुं शक्यते। नित्यविधिरपि नित्यविधिः इत्यस्य कोऽर्थः नित्यविधिना यद् विधीयते तद् अवश्यकर्तव्यम् इति ज्ञातुं शक्यते। अकरणे प्रत्यवायो भवति इति ज्ञातुं शक्यते। यद्यपि करणे सति न केवलं प्रत्यवायपरिहारमात्रम् अपितु कश्चित् अभ्युदयोऽपि भवति इति निरूपितं भाट्टरीत्या। परन्तु किमर्थं कर्तव्यम्? अभ्युदयः यः भवति सः मम मास्तु इति कृत्वा कश्चित् पुरुषो न प्रवर्तेत। तस्मात् अकरणे प्रत्यवायः अवश्यं कल्पनीयः। इत्युक्ते अवश्यकर्तव्यत्वम् इति आवश्यकत्वांशः कथम् उपस्थाप्यते इत्युक्ते प्रत्यवाय निरूपणेनैव। अकरणे प्रत्यवायो भवति। एवञ्च केवलम् अभ्युदयो भवति इति यदि स्यात् तर्हि अभ्युदयस्तु कर्मान्तरेणापि सम्भवति। तस्मात् इदमेव कर्तव्यं, सन्ध्यावन्दनमेव कर्तव्यम् इति कुतः? सन्ध्यावन्दनं मास्तु, अन्येनापि कर्मणा अहम् अभ्युदयं सम्पादयिष्यामि इत्येवं रीत्या यदि कश्चित् पुरुषश्चिन्तयेत् तर्हि तस्य अवश्यकर्तव्यत्वप्रतीतिर्न स्यात्। तस्मात् नित्यकर्मस्थले अवश्यकर्तव्यत्वं यदि बोधनीयं तर्हि प्रत्यवायपरिहारार्थत्वं वक्तव्यम्। अकरणे प्रत्यवायो भवति इत्येतत् कल्पनीयम्। तत्र अवश्यकर्तव्यत्वं कथं ज्ञायते इत्युक्ते निमित्तश्रुत्या ज्ञायते इति। निमित्तं बोधयति। निमित्तवाचकं पदं सप्तम्यन्तेन निर्दिश्यते प्रायेण। राहुपरागे स्नायात् इत्येवं सप्तमी श्रुतिः निमित्तं बोधयति इति वर्तते। बहुत्र उपलब्धुं शक्यते। एवञ्च निमित्तं यदा ज्ञायते, निमित्तं नाम किम् इत्युक्ते स्वज्ञाने सति अवश्यम् अनुष्ठापकत्वं निमित्तत्वम् इति। इदं निमित्तस्य लक्षणम्। एवञ्च अवश्यानुष्ठापकत्वरूपं निमित्तत्वं निमित्तश्रुतिबलाद् अवगतं तत् रक्षणीयं भवति। तत् रक्षणाय किं क्रियते इत्युक्ते अकरणे प्रत्यवायः कल्प्यते इति। एवञ्च अकरणे प्रत्यवायस्तु अवश्यं भवति इति अङ्गीक्रियते एव नित्यस्थले। तत्र विशेषकः भाट्टमते इति चेत् वेदान्तिमतेपि अयं विशेषः अस्ति। कः? करणे सति प्रत्यवायपरिहारमात्रं न, किन्तु पापक्षयोऽपि भवति, अभ्युदयविशेषोऽपि भवति इत्यपि अङ्गीक्रियते। प्राभाकरैस्तु तन्नाङ्गीक्रियते इति विशेषः। अनन्तरं काम्यविधयः यदा दृश्यन्ते, काम्यविधिस्थले फलविशेषः भवति। पुण्यद्वारा अदृष्टद्वारा इष्टप्राप्तिः भवति। इष्टप्राप्त्यर्थो विधिः काम्यविधिः इति वक्तुं शक्यते। कुत्रचित् पापपरिहारार्थोऽपि भवति। पापपरिहारार्थमपि यत्किञ्चित् चोद्यते सः काम्य एव विधिः। इत्युक्ते पापपरिहारो भवति इत्युक्ते प्रायश्चित्तम् इत्युच्यते। प्रायश्चित्तविधिः इति उच्यते। प्रायश्चित्तविधिः इति कथं ज्ञायते इत्युक्ते तत्र प्रायश्चित्तविधिः वस्तुगत्या काम्यविधिरपि भवति, नैमित्तिकविधिरपि भवति। नित्यनैमित्तिकयोः को भेदः इति मया पूर्वमेव उक्तं। नियतनिमित्तकत्वं नित्यत्वम्, अनियतनिमित्तकत्वं नैमित्तिकत्वम् इति। नित्यस्थले नैमित्तिकस्थले च निमित्तसम्बन्धः वर्तते। तत्र निमित्तं यदि नियतं भवति तर्हि नित्यम् इत्युच्यते, नित्यकर्म इत्युच्यते। निमित्तं यदि कादाचित्कं भवति, पूर्वं निश्चय अनर्हं भवति, तर्हि नैमित्तिकं कर्म इत्युच्यते इति तयोः भेदः। प्रायश्चित्तविधिरपि नैमित्तिकविधिरेव। इत्युक्ते पापं निमित्तीकृत्य इदं कर्तव्यम् इत्युच्यते। किमर्थं? पापपरिहारार्थं। पापपरिहारश्च अस्माकं काम्यः, परन्तु तत्र अवश्यकर्तव्यत्वं नास्ति। अवश्यकर्तव्यत्वं नास्ति इत्यस्य कोऽर्थः? प्रायश्चित्तं यदि नानुष्ठीयते तर्हि कृतं पापं तत्रैव तिष्ठति इत्येव। अतिरिक्तं पापं उत्पद्यते इति नास्ति। सम्यक् अवगन्तव्यं। प्रायश्चित्तस्य अननुष्ठानेन कश्चन अन्यः प्रत्यवायो भवति इति नास्ति। किञ्चित् चौर्यं कृतम् इति मन्यता, तेन किञ्चित् पापम् उत्पन्नम्।
चौर्यं कृतं चेत् तत्र इदं प्रायश्चित्तम् इति पश्चात् ज्ञातं। तत् प्रायश्चित्तं केनचित् नानुष्ठीयते चेत् किं भविष्यति इत्युक्ते चौर्यकरणेन यत् पापम् उत्पन्नं तस्य यत् अनिष्टं फलं तत् भोक्तव्यं भविष्यति इत्येव नियमः। न तु प्रायश्चित्त अकरणेन अन्यः कश्चन प्रत्यवायो भवति इति, तथा तु नास्ति। तस्मात् प्रायश्चित्तानाम् अवश्यकर्तव्यता नास्ति। अवश्यकर्तव्यता इत्यस्य अर्थः तस्य अकरणे प्रत्यवायो भवति इत्यभिप्रायः। एवञ्च नित्यत्वम् इत्यस्य अवश्यकर्तव्यत्वम् इत्यर्थः। नित्यविधिस्थले अवश्यकर्तव्यत्वं नाम अकरणे प्रत्यवायो भवति इति। एवञ्च अकरणे प्रत्यवायः यत्र न सम्भाव्यते सः नित्यविधिः इति नैव वक्तव्यम् इति। प्रायश्चित्तविधिस्थले इदं प्रायश्चित्तविधानम् इति कथं ज्ञायते इत्युक्ते तत्र निमित्तम् अन्यत्र निषिद्धं भवति। अन्यत्र निषिद्धस्य निमित्तत्वं यदा ज्ञायते तर्हि प्रायश्चित्तविधिः इति अवगन्तव्यम्। अनृतं वदन् एवं कुर्यात् इति उच्यते। आहिताग्निरपशब्दं प्रयुज्य सारस्वतीं साङ्ग्रहणीम् इष्टिं निर्वपेत् इत्युच्यते। अपशब्दं प्रयुज्य इदं निर्वपेत् इत्युच्यते खलु। तर्हि इदं प्रायश्चित्तम्। अपशब्दप्रयोगस्तु अन्यत्र निषिद्धो वर्तते। न म्लेच्छितवै नापभाषितवै इति याज्ञे कर्मणि नियमः, अन्यत्र तु अनियमः। लोकव्यवहारे तु नाम अपशब्दो नाम असभ्यशब्दः इत्यर्थो न। अपशब्दो नाम असंस्कृतशब्दः, संस्कृतनियमेन असंस्कृतशब्दः, व्याकरणादिना असंस्कृतशब्दः अपशब्दः। प्रायेण अस्माकं भाषाशब्दाः सर्वेपि तत्र उक्त अपशब्दकोटौ प्रविशति। तेषां प्रयोगः क्रियते चेत् प्रत्यवायो भवति वा इत्युक्ते सामान्यतः प्रत्यवायो न भवति। याज्ञे कर्मणि कर्म मध्ये नियमः क्रियते। आहिताग्निः अपशब्दं प्रयुज्य इत्युक्ते कर्म मध्ये असंस्कृतं शब्दं प्रयुज्यते चेत् कश्चन प्रत्यवायो भवति। तस्य परिहाराय प्रायश्चित्तं विधीयते काञ्चन इष्टिं कुर्यात् इति। इदानीं निमित्तं किं भवति इत्युक्ते अन्यत्र निषिद्धस्य निमित्तत्वं यदा भवति तर्हि प्रायश्चित्तविधिः इति निर्णयितुं शक्यते। एवं रूपेण प्रायश्चित्तविधयः ज्ञातव्याः। अनन्तरम् उपसंहारविधिः, पर्युदासविधिः एतत् सर्वं तत्रैव पठितम्। अनारभ्याधीतविधिः, प्राकरणिकविधिः इदमपि तस्माभिः ग्रन्थे एव पठितम्। उपदेशः अतिदेशः इति कश्चन विभागः, उपदेशविधिः अतिदेशविधिः इति कश्चन विभागः। अनन्तरं कल्प्याः अपि अनेके विधयः सन्ति। सर्वेपि विधयः प्रत्यक्षविधयः इति न। स्मृतिकल्प्यः विधिः, शिष्टाचारकल्प्यः विधिः, अर्थवादकल्प्यः विधिः, मन्त्रकल्प्यः विधिः, एतादृशकल्प्याः विधयः अनेके भवन्ति। तदपि अवगन्तव्यं। तत्र कल्प्यविधिः यदि प्रत्यक्षविधिविरोधे सति कल्पनं न सम्भवति तदपि तत्र स्थितम्। अर्थकर्म गुणकर्म इति कश्चन विधिविभागः। गुणकर्म इत्युक्ते संस्कारकर्म इति उच्यते। द्रव्यदेवतादीनां संस्काराय अवघातप्रोक्षणादिकं विधीयते, तत्सर्वं गुणकर्म इति उच्यते। गुणकर्म इति व्यवहारः इत्युक्ते उपपदार्थोद्देशेन धात्वर्थो विधीयते। उपपदार्थोद्देशेन धात्वर्थो विधीयते। गुणकर्मस्थले एवं द्रष्टुं शक्यते। व्रीहीन् प्रोक्षति, उपपदार्थः कः? व्रीहिः। तदुद्देशेन धात्वर्थः कः? प्रोक्षणं। तद्विधीयते किल। तर्हि एतादृशविधिः द्रव्यदेवतादिसंस्कारार्थो भवति। संस्कारविधिः इत्युच्यते। संस्कारोऽपि उपयोक्ष्यमाणसंस्कारः उपयुक्तसंस्कारः इति द्विविधः वर्तते। उपयोक्ष्यमाणसंस्कारो नाम उपयोगात् पूर्वं यः संस्कारः सः उपयोक्ष्यमाणसंस्कारः। कार्यान्तरयोग्यताकरणं संस्कारः इति उच्यते। संस्कारो हि गुणाधानेन वा दोषापनयनेन वा भवति इति उच्यते। इदं शाङ्करभाष्येपि आगतं। संस्कारः गुणापनयनाय गुणाधानाय दोषापनयनाय वा भवति इति। तत्त्वज्ञानेन आत्मा संस्क्रियते इति वक्तुं शक्यते वा इत्यत्र समन्वयाधिकरणे विचारकाले इदं भाष्ये आनीतम्। तत्र कार्यान्तरयोग्यताकरणं संस्कारः इति उच्यते। अयञ्च संस्कारः उपयोगात् पूर्वं कश्चन संस्कारो भवति, सः उपयोक्ष्यमाणसंस्कारः। उपयोक्ष्यमाणस्य संस्कारः यथा व्रीहेः अवघातप्रोक्षणादिकम् उपयोक्ष्यमाणसंस्कारः। उपयोगानन्तरमपि कश्चन संस्कारो भवति, सः उपयुक्तसंस्कारः। यथा शेषभक्षणादिकम् उपयुक्तसंस्कारः। शेषभक्षणादिकं श्राद्धादिष्वपि अस्माभिः दृश्यते। तत्र
सः उपयुक्तसंस्कारः। उपयुक्तसंस्कारस्य प्रतिपत्तिविधिः इति कश्चन शब्दः वर्तते। प्रतिपत्तिः प्रतिपत्तिकर्म इत्युच्यते। प्रतिपत्तिः इत्युक्ते उपयुक्तसंस्कारः। उपयुक्तसंस्कारः अनेके उपयुक्तसंस्कारः अस्माकं परिचिताः एव भवन्ति। अनेके उपयुक्तसंस्कारः प्रतिपत्तयः अस्माकं परिचिताः। अन्ततो गत्वा मरणानन्तरम् और्ध्वदेहिकसंस्काराः क्रियन्ते, ते सर्वेपि उपयुक्तसंस्काराः। धर्मानुष्ठानाय उपयुक्तस्य अस्य शरीरस्य संस्कारः सः। धर्मानुष्ठानाय उपयुक्तस्य अस्य शरीरस्य संस्कारः। तस्मिन् शरीरे सर्वांग उपयतत्वम् अपेक्षते। यानि अङ्गानि आसन् तत्र तानि अङ्गानि सर्वाणि अपेक्षन्ते। एतदाधारेण कश्चन नियमः धर्मशास्त्रेषु पश्यन्तु। तत्र नेत्रदानम् इत्यादिकम् उच्यते खलु, हृदयदानम् इत्यादिकं, वृक्कादानम् इत्यादिकं दानविशेषाः इदानीं प्रवर्तन्ते। अस्माकं धर्मशास्त्ररीत्या तेषां कश्चन निषेधः कृतः। तत्र वस्तुगत्या दानं तस्मिन् काले न प्रसक्तं, तथापि तत्र कश्चन तादृशनिषेधः उन्नीयते। कथम् उन्नीयते इत्युक्ते तत्र एवं कश्चन सम्प्रदायः, इदं प्रतिपत्तिकर्म कर्तव्यं खलु, और्ध्वदेहिकसंस्कारः। तस्मिन् कर्मणि द्रव्यं किम् इत्युक्ते इदं शरीरमेव द्रव्यं। प्रतिपत्तिकर्म यदि न क्रियते तर्हि अनेन शरीरेण कृतानां पुण्यकर्मणां फलं पूर्णतया न प्राप्तुं शक्यते इति व्यवहारः। तर्हि धर्मशास्त्रीयव्यवहारः मया उच्यते। तर्हि प्रतिपत्तिकर्मणि द्रव्यं किम् इत्युक्ते संस्कारः। तत्र मरणानन्तरसंस्कारे द्रव्यं किम् इत्युक्ते इदं शरीरमेव द्रव्यं। शरीरस्यैव आहुतिः क्रियते, सत्यं न वा? तस्य शरीरस्य यदि केचन अवयवाः नष्टाः भवन्ति तर्हि किं भवति इत्युक्ते पूर्णता नास्ति। द्रव्ये लोपो जातः। सः धार्मिकैः न सह्यते इति कश्चन व्यवहारो वर्तते इति मया सूचितं तावदेव। एतत् सर्वम् अस्ति धर्मशास्त्ररीत्या। परिपालनीयं वा न वा इति एतत् सर्वम् अन्यो विषयः। धर्मशास्त्ररीत्या अस्ति इति अवगम्यते। एवञ्च इदं प्रतिपत्तिकर्म इति व्यवहारः। यथा श्राद्धं समाप्य प्रदत्तस्य पितृर्थं प्रदत्तस्य पिण्डस्य यत्र कुत्रापि अशुचिस्थले निक्षेपो न क्रियते, किन्तु शुचिस्थले संस्थाप्यते। तत् एकं प्रतिपत्तिकर्म इत्युच्यते। आकीर्णकरता निवर्तकं कर्म प्रतिपत्तिकर्म इति। तस्य दृष्टमपि प्रयोजनमस्ति, अदृष्टमपि प्रयोजनमस्ति। तत्र न्यायप्रकाशे भगवते अर्पितायाः मालायाः शुचिदेशे निक्षेपः प्रतिपत्तिकर्म इत्युक्तम्। इदम् अदृष्टार्थमेव क्रियते, दृष्टादृष्टप्रयोजनं तत्र वर्तते इत्येवम् उच्यते। एवं मया यदि आरभ्यते तर्हि अनेकविधानां विधिवाक्यानाम् इदानीं निरूपणं कर्तुं शक्यते। तत् इदानीं मनसि किमपि आगच्छति तत्सर्वम् आच्छाद्य इदानीम् अग्रे गच्छामि। यतोहि किञ्चित् जैमिनीयशास्त्रस्य पूर्णः परिचयः दातव्यः 15 निमेषेषु इति मन्यते। तस्मात् इदानीं द्वितीयाध्याये वयं स्थिताः। द्वितीयाध्याये अनेके अंशाः सन्ति। कर्मभेदो निरूप्यते, तत्सम्बन्धिनः अनेके अंशाः मध्ये मध्ये उच्यन्ते। अनन्तरं तृतीयाध्यायो नाम अङ्गाङ्गिभावबोधकः अध्यायः। मया आरम्भे एव उक्तं कर्मणः अनुष्ठानाय कर्मस्वरूपं ज्ञातव्यं। प्रथमतः कर्मणि धर्मे प्रमाणानि ज्ञातव्यानि। अनन्तरं विशिष्य तस्य स्वरूपम् इतरव्यावृत्तरूपेण अवगन्तव्यम्। अनन्तरं कानि तस्य अङ्गानि इत्यवगन्तव्यं। तदर्थं तृतीयाध्यायः आरब्धः। अनन्तरं प्रयोज्यप्रयोजकभावः इति कश्चन विषयः। अयं प्रयोज्यप्रयोजकभावः चतुर्थाध्याये चिन्त्यते। प्रयोज्यप्रयोजकभावो नाम कः इत्युक्ते अनुष्ठापक अनुष्ठाप्यभावः इति तस्य इदं कर्तुं शक्यते। अर्थान्तरेण शब्दान्तरेण अर्थः कथयितुं शक्यते। प्रयोज्यत्वं नाम अनुष्ठाप्यत्वम् इति। इत्युक्ते अङ्गम् इति कृत्वा नियमेन अनुष्ठेयम् इति न आगच्छति। तत्र अनुष्ठापकम् अपि अपेक्षते। किं तद् अनुष्ठापकम्? एकैकस्यापि अनुष्ठापकं किम् इति परीक्ष्यते। यदि अनुष्ठापकम् अस्ति तर्हि अनुष्ठीयते, यदि अनुष्ठापकं नास्ति तर्हि न अनुष्ठीयते इति तत्र स्थितिरस्ति। तस्मात् अनुष्ठाप्य अनुष्ठापकभावः अङ्गाङ्गिभावापेक्षया किञ्चित् विलक्षणः। विहितत्वमात्रेण अङ्गत्वं भवति, परन्तु
अङ्गस्य सतः अनुष्ठानम् इति यद्यपि उत्सर्गः अस्ति तथापि तत्र यदि अन्तः गच्छामः तर्हि तत्र विशेषोऽपि भवति, विशेषाः अपि अनेके भवन्ति। अङ्गमपि सत् किञ्चित् नानुष्ठीयते इति भवति। तर्हि अनुष्ठापकं वर्तते चेत् अनुष्ठीयते, नो चेत् नानुष्ठीयते। तर्हि अनुष्ठेयं न वा इति निर्णयकरणाय अनुष्ठापकम् अस्ति वा इति परीक्षणीयं। तदर्थं चतुर्थाध्यायः प्रवृत्तः अस्ति। अनन्तरं पञ्चमाध्यायः। यदा अनुष्ठेयम् इति निश्चितं खलु, चतुर्थाध्यायस्थविचारेण अनुष्ठेयत्वं यदा निश्चीयते ततः परं किं भवति, का आकाङ्क्षा भवति, केन क्रमेण अनुष्ठेयम् इति आकाङ्क्षा भवति। तर्हि प्रयोगविधिः कथं कल्पनीयः इति क्रमम् अज्ञात्वा प्रयोगविधिः कल्पयितुं न शक्यते इति कृत्वा क्रमो ज्ञातव्यः। तदर्थं क्रमबोधकानि प्रमाणानि चिन्त्यन्ते, तदर्थं चतुर्थाध्यायः भवति। एवं चतुर्थाध्यायेन क्रमो निरूप्यते इति संक्षेपेण वक्तुं शक्यते। क्रमसम्बन्धिनः अनेके अंशाः आवृत्तिविषये अनावृत्तिविषये अनेके न्यायाः तत्सम्बन्धिनः भवन्ति। ते सर्वेपि तत्र पञ्चमाध्याये निरूप्यन्ते। एवञ्च अनुष्ठेयत्वम् अवगतम्, अनुष्ठाने क्रमः ज्ञातः, प्रयोगविधिश्च अवगतः। इतः परम् अनुष्ठातुः विषये ज्ञातव्यम्, अनुष्ठाता कीदृशो भवेत् इति। तस्मात् अधिकारश्चिन्त्यते इति अधिकाराध्यायः षष्ठाध्यायः इत्युच्यते। षष्ठाध्याये तत्र अधिकारिणां विशेषाः के, कस्य कस्य कर्मणः कीदृशः अधिकारश्चिन्तनीयः, तत्र फलं कीदृशं भवितुमर्हति, फलभोक्ता कः भवति, फलभोक्तृत्वं कीदृशमस्ति इत्यादि विषये बहुविधकर्मसम्बन्धिनः विचाराः भवन्ति। इदं सर्वं कथम् अवगन्तव्यं नाम मुख्यं प्रमेयम् इदं तस्य अध्यायस्य इत्येव मया इदानीं वर्ण्यते। तद् अवान्तरप्रमेयानि अनेकानि भवन्ति। पूर्वोक्तरीत्या प्रत्यधिकरणं यद्यपि कर्मसम्बन्धि किमपि निरूप्यते इत्येव प्रतीयते स्थूलदृशां, तथापि सूक्ष्मदृशां तत्र न्यायविशेषाः व्युत्पाद्यन्ते, शाब्दन्यायाः प्रत्यधिकरणमिव। यद्यपि प्रत्यधिकरणं कश्चन नूतनो न्यायः व्युत्पाद्यते इति न वक्तुं शक्यते, बहुष्वधिकरणेषु व्युत्पाद्यते। अनन्तरस्मिन् अधिकरणे अनन्तरेषु बहुषु अधिकरणेषु तेषां न्यायानां सञ्चारो भवति न वा इति परीक्ष्यते। इत्युक्ते द्वयं कर्तव्यमस्ति आचार्येण। प्रथमतः न्यायो व्युत्पादनीयः, शाब्दन्यायतत्त्वानि व्युत्पादनीयानि। अनन्तरं व्युत्पादितानां तेषां न्यायानां सञ्चारस्थलं किं, कुत्र सञ्चारो भवति कुत्र न भवति इत्येतत् परीक्षणीयं। तदर्थमपि बहून्यधिकरणानि वर्तन्ते। एवं विधा न्याय इत्युक्ते न्यायदृष्ट्या न्यायसमालोचनदृष्ट्या अधिकरणानां परीक्षणम् इत्युक्ते तत् तात्पर्यपरीक्षणम् इति रीत्या भवति। कर्मानुष्ठानं कथम् इति तत्सम्बन्धिनः विचाराः इत्यपि अन्या दृष्ट्या इमान्यधिकरणानि पठितुं शक्यन्ते। एवं स्थितिरस्ति अस्य शास्त्रस्य। तत्र लौकिकन्यायाः, शाब्दन्यायाः, वैयाकरणन्यायाः सर्वेपि न्यायाः इदानीं तात्पर्यनिरूपणाय तत्र परीक्ष्यन्ते इति स्थितिः द्रष्टुं शक्यते। प्रत्यधिकरणं, दोषचिन्तनं, दोषाणां प्राबल्यदौर्बल्यभावचिन्तनम् इत्येतत् सर्वम् उद्देश्यविधेयभावनिर्णयाय, विधिवाक्यानाम् उद्देश्यविधेयभावनिर्णयाय क्रियते। तत्र तु क्रियमाणो विचारस्तु कर्मविधिवाक्येषु क्रियते इति कृत्वा स्थूलदृशां किं प्रतीयते, अत्र यागसम्बन्धि किमपि विचार्यते इत्येव प्रतीयेत। परन्तु शास्त्रस्य उद्देश्यं तावन्मात्रं न इति तु अस्माभिः न विस्मर्तव्यम् इति सूचयामि। एतावता षष्ठाध्यायस्थविचारमपि परिसमाप्य अहं सप्तमाध्यायं गच्छामि। सप्तमाध्यायः अष्टमाध्यायश्च अतिदेशचिन्तार्थं प्रवृत्तः। पूर्वमेव उक्तं प्रकृतितः अङ्गानि विकृतौ अतिदिश्यन्ते इति। प्रकृतिविकृतिभावो नाम कः इति तदानीमेव ग्रन्थपठनकाले अस्माभिः उक्तं। तत्र बहुभिः तत्र सम्यक् बोधो बहूनां जातो वा इति न वा इति नाहं जाने, यतः विस्तरेण वक्तुम् अवकाशो नासीत्। विकृतियागो नाम प्रकृतियागस्य अङ्गम् इत्यादिकं न चिन्तयन्तु, तथा नास्ति। विकृतियागो नाम अन्य एव यागः, प्रकृतियागेन सह तस्य अङ्गाङ्गिभावः इत्यादिकं नास्ति। प्रकृतियागः अन्यः, विकृतियागः अन्यः। केवलं तत्र अङ्गानाम् उपदेशः प्रकृतियागस्य कृते उपदेशो भवति। तान्येव अङ्गानि स्वीकृत्य विकृतियागः क्रियते तावदेव। तत्र अङ्गाङ्गिभावादिकम् अस्ति इति न भ्रमो न सम्पादनीयः।
प्रकृतिविकृतिभावस्तु कथं निश्चीयते इत्युक्ते सादृश्यं दृष्ट्वा क्वचित् निश्चीयते, कुत्रचित् निश्चेतव्यं नास्ति। श्रुतिरेव साक्षात् अतिदेशम् उपदिशति, अतिदेशकर्तव्यः इति बोधयति। यथा व्याकरणशास्त्रे अतिदेशसूत्रम् इति भवति। वाचनिकः अतिदेशः, वचनमेव साक्षात् अतिदेशं करोति। एतादृश अतिदेशवाक्यानि अत्रापि भवन्ति। समानमितरच्छेनेन इत्येकम्, इषुः इति कश्चन एकाहः यागः। तत्र कानि अङ्गानि भवन्ति इत्युक्ते काञ्चित् अङ्गानि विधाय समानमितरच्छेनेन इत्येकं वाक्यं दृश्यते। इदं वाक्यं किं करोति? यानि तत्र अङ्गानि दृश्यन्ते, उपदिष्टानि अङ्गानि, तानि विहाय अन्यानि सर्वाणि श्येनयागात् अतितिष्ठव्यानि इति साक्षादेव वचनं बोधयति। तर्हि अयं वाचनिक अतिदेशः इति उच्यते। अतिदेशस्तु सामान्यतः प्रत्यक्ष वचनादिदेशः नामादिदेशः इति द्विधा विभज्यते। वचनादिदेशः नामादिदेशः इति द्विविधः अतिदेशः। तत्र वचनादिदेशोऽपि त्रिविधः। प्रत्यक्षवचनादिदेशः, कल्पितवचनादिदेशः, द्विविधः इति पर्याप्तं। प्रत्यक्षवचनादिदेशः, कल्पितवचनादिदेशः इति। तत्र प्रत्यक्षवचनादिदेशस्यैव मया उदाहरणम् इदानीम् उक्तं, समानमितरच्छेनेन इति। एतद्ब्राह्मणान्येव पञ्चहवींषि इत्यादिकं तत्र उदाहरणं। साक्षादेव वेदवचनम् आगत्य अस्माकं कृते अतिदेशः कर्तव्यः इति बोधयति। यदा तत्र वचनं नास्ति तदानीम् अस्माभिः किं कर्तव्यं? युक्त्या अतिदेशः कल्पनीयः। तर्हि कल्पितवचनेन अतिदेशः क्रियते। कल्पितवचनं कथं भवति इत्युक्ते प्रकृतिवत् कर्तव्या इत्येवं वचनं कल्पनीयम् इत्यर्थः। तदेव तत्र कल्पनमपि त्रिविधं। सादृश्यकल्पितवचनादिदेशः, स्थानापत्तिकल्पितवचनादिदेशः, आश्रयतो धर्मादिदेशः इति त्रिविधम् इत्युच्यते। तत्र सादृश्यकल्पितवचनादिदेशस्यैव उदाहरणं सौर्येष्टिः। दर्शपूर्णमासात् सौर्येष्टेः सादृश्यमस्ति। सादृश्यं बहुविधं परीक्ष्यते। द्रव्यसादृश्यं, देवतासादृश्यम्, उभयविधं सादृश्यं। तर्हि द्वयोः सादृश्ययोर्मध्ये विरोधो यदि भवति तर्हि किं कर्तव्यम् इत्यादि विचाराः सप्तमाध्याये क्रियन्ते। अनन्तरम् अष्टमाध्याये च क्रियन्ते। सप्तमाष्टमाध्यायौ अतिदेशविचाराय एव प्रवृत्तौ। विशिष्य प्रकृतिविकृतिभावः कुत्र कुत्र भवति इत्ययं विचारः अष्टमाध्याये क्रियते इति कृत्वा अतिदेशविशेषचिन्ता इति अष्टमाध्यायस्य प्रमेयं निरूप्यते। सामान्यतः इष्टयः सर्वाः अपि दर्शपूर्णमासविकृतयः भवन्ति। तत्रापि इष्टीनां मध्ये पुनः प्रकृतिविकृतिभावाः भवन्ति इत्यपि अवगन्तव्यं। मूलप्रकृतिः इत्युक्ते दर्शपूर्णमासौ इष्टीनां सर्वासां मूलप्रकृतिः। वस्तुगत्या पशुयागोपि अग्निशोमीय पशुयागः सान्नाय्ययागविकृतिभूतः इति उच्यते। सान्नाय्ययागो नाम दधिपयो यागः इति दर्शपूर्णमासान्तर्गतः वर्तते। तत्र पशुयागस्यापि हविः किं भवति इत्युक्ते पशोः अङ्गानि खलु, सादृश्यं तथापि चिन्त्यते। पशुप्रभवद्रव्यत्वसाम्यादिति। क्षीरं पशुप्रभवद्रव्यं, हृदयादिकमपि पशुप्रभवद्रव्यं भवति। एवं सादृश्यं भवति खलु। एतादृशमपि सादृश्यं तत्र प्रकृतिविकृतिभावचिन्तनाय उपयुज्यते इत्यवगन्तव्यम्। तथा च अग्निशोमीयपशुयागः पयोयागस्य विकृतिः इति निर्णीयते। अनन्तरम् अग्निशोमीय पशुयागः अन्येषां सर्वेषां पशुयागानां प्रकृतिः भवति। अनन्तरं पशुगणाः कुत्रचित् भवन्ति। तस्य तु एकादशिनः इति कश्चन पशुयागः प्रकृतिः इत्युच्यते। एवं रूपेण बहु न वक्तुं शक्यते। तत्र अवान्तरप्रकृतिविकृतिभावाः अनेके भवन्ति। सोमयागानां सर्वेषामपि अग्निष्टोमसोमयागः प्रकृतिः इत्युच्यते। अनन्तरं तु सोमयागस्य अनेकाः संस्थाः भवन्ति। उक्थ्यं, षोडशी, अतिरात्रम्, आप्तोरियामः इत्यादि सप्तसंस्थाः भवन्ति इत्युक्तं। संस्था इति शब्दस्य परिसमाप्तिः इत्यर्थः। येन स्तोत्रेण इत्युक्ते स्तोत्राणाम् आधिक्यं भवति। उत्तरोत्तरसंस्थासु स्तोत्राणाम् आधिक्यं भवति इत्युच्यते। मया तदानीमेव उक्तमासीत् अतिरात्रः, आप्तोरियामः, वाजपेयः इदं सर्वं स्तोत्राणां नामानि भवन्ति। तेन स्तोत्रेण स्तोत्रक्रिया तत्र समाप्यते। इत्युक्ते स्तोत्रकार्यक्रमे अन्तिमं स्तोत्रं यदस्ति तत् स्तोत्रनाम्ना सः क्रतुः सोमयागः अभिधीयते, व्यवह्रियते इति द्रष्टुं शक्यते। अतिरात्रस्य अग्निः इत्यपि शब्दप्रयोगः क्रियते। अग्निः इत्युच्यते। कुतः अग्निः इत्युच्यते इत्युक्ते तत्र अग्निशब्देन स्थण्डिलम् उच्यते। स्थण्डिलं नाम चितिः। तत्र
गरुडस्य शेनस्य आकारेण शेनचितिः इत्युच्यते। शेनस्य आकारेण शेनपक्षिणः आकारेण किञ्चित् किं भवति स्थण्डिलम् इत्युच्यते। स्टेज् रूपेण किञ्चित् निर्मीयते, तस्य उपरि आहवनीयाग्निकुण्डं संस्थाप्य तत्रैव आहुतयो भवन्ति इति वर्तते। उत्तरवेदिः इति उच्यते। सोमयागे कः विशेषः इत्युक्ते उत्तरवेदिः इति भवति। तस्याम् उत्तरवेद्यां स्थण्डिलं निर्माय तदुपरि आहवनीयाग्निकुण्डं निक्षिप्य तत्र द्रव्याणां सोमद्रव्यस्य सोमरसस्य प्रक्षेपः क्रियते इति विशेषः। तत्र इदं चितिः वैकल्पिकरूपेण विहितः वर्तते इति कृत्वा तत्र चितिः वर्तते खलु, वैकल्पिकरूपेणापि भवति इति कृत्वा तत्र तन्नाम्ना अपि तस्य व्यवहारो भवति। अग्निशब्दस्य तत्र स्थण्डिलमर्थः, न तु ज्वलनः इत्यर्थे तत्र अग्निः इति नोच्यते। स्थण्डिलं शेनचितिः निर्मीयते खलु, सा एव चितिः अग्निशब्देनापि व्यवह्रियते। तस्मात् सः अग्निः तत्र वर्तते इति कृत्वा सोमयागोपि अग्निः इति उच्यते। आम्, नचिकेतसः अग्निविद्या इति उच्यते खलु। इयमेव अग्निविद्या। तत्र याः इष्टकाः यावतीर्वा यथा वा इत्यादिना तत्र इष्टकानां स्थापनं कथं कर्तव्यम् इति तत्र उपदिष्टं, यमेन उपदिष्टम् इति कठोपनिषदि दृश्यते। तत्र इयमेव अग्निविद्या नाम इयमेव तत्र स्थण्डिलनिर्माणम् इत्यर्थः। तस्य किञ्चित् अवान्तरं फलम् इत्यादिकम् उक्तं वर्तते इति सोमयागस्य स्थितिः। अनन्तरं सत्रयागाः अनेके भवन्ति। ते सर्वे सत्रयागाः सोमयागस्य विकृतयः। अनन्तरम् अहीनयागाः तेपि सोमयागस्य विकृतयो भवन्ति। वस्तुगत्या ते सर्वेपि सोमयागा एव, सोमद्रव्यकाः एव ते सर्वेपि यागाः। तत्र सोमयागस्य एवं विभागः क्रियते। एकाहः अहीनं सत्रम् इति, एकाहः अहीनः अहीनम् इति, अहीनः इति पुल्लिङ्गशब्दः, सत्रम् इति। अहीनशब्दः अह्नखकृतौ इति खप्रत्ययान्तशब्दः। तत्र अह्नां समाहारो भवति, अह्नां समूहो भवति इति उच्यते। एकाहः अहीनः इत्युक्ते एकस्मिन् अहन्येव प्रधानयागः यस्मिन् सोमयागे भवति सः एकाहः। तस्य अनुष्ठानाय 5 दिनानि अपेक्षन्ते साङ्गोपाङ्गम् अनुष्ठानाय। यस्मिन् सोमयागे अधिकानि सुत्यादिनानि, सुत्यादिनम् इत्युच्यते, प्रधानं यस्मिन् दिने अनुष्ठीयते तत् सुत्यादिनम् इत्युच्यते। सुत्यादिनानि अधिकानि भवन्ति। ते सोमयागाः तत्र अहीनशब्देन उच्यन्ते। तत्र द्विरात्रं, त्रिरात्रं, चतुरात्रं, पञ्चरात्रम् इत्येवं रीत्या रात्रिशब्देन केवलं रात्रिः उच्यते इति न, अहोरात्रम् इत्यर्थः। दिनानि भवन्ति इत्यर्थः। तत्र दिनमिति वा रात्रमिति वा वक्तव्यं। लोके अस्माभिः एकं दिनम् इत्युच्यते, तद् रात्रिः इति वा वक्तुं शक्यते, तावदेव। एवञ्च तत्र साधिकाः सोमयागाः तत्र कथं वक्तव्यम् इत्युक्ते 11 दिनपर्यन्तं यदि भवति तर्हि अहीनम् इत्युच्यते। 12 दिनमारभ्य यदि अधिकं भवति तर्हि सत्रयागः इत्युच्यते। तत् सहस्रसंवत्सरसत्रपर्यन्ताः विस्तृताः यागाः भवन्ति। सहस्रसंवत्सरसत्रस्य अनुष्ठानाय संवत्सरः पूर्णतया अपेक्षते। बहुकालव्यापी कार्यक्रमः भवति। एवं रीत्या सोमयागाः भवन्ति। अनन्तरं राजसूया आदि यागाः भिन्नाः, तत् राज्ञां कर्तव्याः भवन्ति। एवं रूपेण कर्मणां स्वभावाः वर्तन्ते। तत्सर्वं सप्तमाध्याये प्रकृतिविकृतिभावो निरूपितः। अनन्तरम् अष्टमाध्यायेपि स एव विषयः। नवमाध्यायस्तु ऊहाध्यायः। ऊहो नाम तत्र प्रकृतिसम्बन्धिनपदार्थस्य विकृतौ अन्यथा भावो यदि भवति तर्हि ऊहः इत्युच्यते। अतिदेशानन्तरम् ऊहश्चिन्त्यते। अतिदेशस्तु वस्तुगत्या प्रकृतौ अपि भवति, प्रकृतितः विकृतौ एव अतिदेशः इति न, प्रकृतौ अपि कदाचित् स्थानापत्यतिदेशः इति उच्यते। सोमस्थाने यदि अन्यत् किञ्चित् द्रव्यम् आगतं तर्हि सोमस्य ये संस्काराः ते सर्वेपि तस्य द्रव्यस्य क्रियन्ते। कदाचित् राजा यदि कर्ता भवति तर्हि राजन्यस्य कृते अन्यत् किञ्चित् द्रव्यं शेषभक्षणार्थं देयम् इति भवति। तर्हि तत्र ते संस्काराः अत्र अतिदिश्यन्ते इति व्यवहारः। एवञ्च अतिदेशस्तु केवलं प्रकृतौ अपि भवति, प्रकृतितः विकृतौ एव अतिदेशः इति न, प्रकृतौ अपि परस्परम् अतिदेशाः चिन्त्यन्ते। परन्तु ऊहस्तु तथा न। ऊहस्तु प्रकृतितः विकृतौ अतिदेशे जाते, अनन्तरम् ऊहश्चिन्त्यते। ऊहस्त्रिविधः इत्युच्यते। सामोहः, संस्कारोहः, मन्त्रोहः इति। मन्त्रोह एव अस्माकं प्रसिद्धः। दर्शपूर्णमासे प्रयुज्यमानस्य आग्नेयमन्त्रस्य सौर्ये प्रयोगः यदि भवति तदानीम् एकस्य पदस्य परित्यागं कृत्वा पदान्तरं संस्थाप्य क्रियते इति।
तत्र एकदेशविकृतम् अनन्यवत् इति न्यायेन मन्त्रस्तु स एव, तथापि किं भवति पदान्तरं प्रक्षेप्तव्यमिति। तर्हि सूर्यदेवता अग्निदेवतास्मारकस्य मन्त्रस्य सौर्येष्टौ स्मारकत्वसम्पादनाय सूर्यवाचकपदस्य प्रक्षेपः क्रियते, सः मन्त्रोहः इति उच्यते। अनन्तरं सामोहः इति भवति, तस्य निरूपणं कर्तुं कश्चन अवकाशः अधिकः अपेक्षते इति कृत्वा तत्यज्यते। संस्कारोः नाम संस्काराः यथा अवघातप्रोक्षणादयः व्रीहौ विहिताः, यदि कस्यांश्चित् विकृतौ व्रीहि स्थाने श्यामाको धान्यान्तरं विहितं तर्हि धान्यान्तरे क्रियते, सः संस्कारोहः इति उच्यते। अनन्तरं बाधस्तु दशमाध्यायस्य विषयः। प्राप्तबाधः अप्राप्तबाधः इति द्विविधो बाधो वर्तते। प्राप्तबाधस्तु तृतीयाध्याये चिन्त्यते। श्रुतिलिङ्गादीनां पूर्वपूर्वप्रमाणेन उत्तरोत्तरप्रमाणस्य यो बाधः सः अप्राप्तबाधः इत्युच्यते। दशमाध्याये तु प्राप्तबाधः निरूप्यते। प्राप्तबाधस्तु त्रिविधः इत्युक्तं प्रत्याम्नानात् प्रतिषेधात् अर्थलोपाच्च इति त्रिविधो बाधः दशमाध्याये निरूप्यते। अनन्तरं सावकाशनिरवकाशन्यायेन बाधः, सामान्यविशेषन्यायेन बाधः इत्यादयः अनेके बाधप्रकाराः दशमाध्याये चिन्त्यन्ते। तत्सम्बन्धिनः न्यायाश्च व्युत्पाद्यन्ते। अनन्तरं तन्त्रं प्रसङ्गः इति 11-12 विषयो। तन्त्रं नाम अनेकोद्देशेन सकृदनुष्ठानं तन्त्रम् इति। इत्युक्ते अनुष्ठानं सकृदेव भवति अनेकोद्देशेन, तादृशम् अनुष्ठानम् उत्सर्गतः इत्युक्ते अङ्गानां सह अनुष्ठानं प्राप्तं। यदा तु एकस्मिन् क्षणे युगपदेव अनुष्ठानं कर्तुं शक्यते द्वयोरङ्गयोः, तर्हि युगपदनुष्ठानं कर्तव्यम् इति व्यवस्था। तत् कुत्र भवति कुत्र न भवति इति विचार्यते तन्त्राध्याये। अनन्तरं प्रसङ्गाध्यायो नाम अन्यतः उपकारलाभप्रयुक्त अङ्ग अननुष्ठानं प्रसङ्गः इति। अयं प्रसङ्गः, तस्य विषये इदानीं विस्तरेण निरूपयितुम् अस्माकम् अवकाशो नास्ति। एवञ्च अत्यन्तं संक्षेपेण मया 12 लक्षण्याः विषयाः निरूपिताः। इदानीं वयं ग्रन्थं प्रविशामः, अर्थसङ्ग्रहं प्रति पुनः आगच्छामः। तत्र विधिनं मन्त्रनामधेय निषेध अर्थवादानां निरूपणं कृत्वा अयं ग्रन्थः उपसंह्रियते। तत्र अन्तिमः अंशः भवति अर्थवादः इति। अर्थवादविषये अस्माभिः बहुधा उक्तमेव विचारमध्ये। इदानीं ग्रन्थरीत्या पश्यामः। प्राशस्त्य निन्दा अन्यतरपरं वाक्यम् अर्थवादः इति। अर्थवादस्तु प्रथमतः द्विविधः वक्तव्यः, विधिशेषभूतः निषेधशेषभूतश्च। विधिशेषभूतः अर्थवादः किं करोति इत्युक्ते विधिवाक्येन यद् विधीयते तस्य स्तुतिं करोति। स्तुतिं प्राधान्येन करोति। मया ह्यः उक्तरीत्या भङ्ग्यन्तरेण अन्यदपि किञ्चित् ज्ञापयितुं प्रभवति अर्थवादवाक्यम्। एवं निषेधवाक्यशेषभूतः अर्थवादः निषेध्यस्य निन्दां करोति इति निवर्तनोन्मुखं पुरुषं करोति। विधिवाक्यशेषभूतस्तु अर्थवादः पुरुषं प्रवृत्त्युन्मुखं करोति इति तयोः प्रयोजनभेदः अस्ति। तस्य च लक्षणया प्रयोजनवदर्थपर्यवसानम् इति। प्रयोजनवदर्थपर्यवसायित्वं साक्षात् यद्यपि न भवति, तथापि प्राशस्त्यबोधनद्वारा विधिवाक्येन सह अन्वयं प्राप्य अर्थवादवाक्यं सार्थकं भवति इति उच्यते। तथा हि अर्थवादवाक्यं हि स्वार्थप्रतिपादने प्रयोजनाभावात् विधेयनिषेध्ययोः प्राशस्त्यनिन्दितत्वे लक्षणया प्रतिपादयति। बहूनाम् अर्थवादवाक्यानां सिद्धवस्तुप्रतिपादकानां केवलं तत्र विधेयस्य गुणकीर्तनमात्रेण प्रयोजनं नास्ति। यतोहि प्रयोजनं नास्ति इत्यस्य अर्थः अनुष्ठानपर्यन्तं बोधः जननीयः, तदानीमेव वाक्यं सार्थकं भवति। यदि अनुष्ठानसम्बन्धिनं कञ्चन बोधं न जनयति तर्हि वाक्यस्य अनुष्ठानशास्त्रे धर्मशास्त्राङ्गत्वं कथं भवति? यतोहि धर्मो नाम अनुष्ठेयः पदार्थः। तत्र अनुष्ठानोपयोगिनम् अर्थम् अबोधयत् यत् वाक्यं तद् वाक्यं सार्थकं न भवति इति कृत्वा प्रयोजनं तस्य न सिद्ध्यति इति कृत्वा प्रयोजनान्यथानुपत्या लक्षणां स्वीकृत्य प्राशस्त्यं बोध्यते इति स्वीकृत्य प्राशस्त्यलक्षणां स्वीकृत्य प्राशस्त्यलक्षणा वाक्यलक्षणा भवति। वाक्यस्य कृत्स्नस्य तादृशमर्थं परिकल्प्य विधिवाक्येन सह एकवाक्यता परिकल्पनीया इति। इयं पदैकवाक्यता इत्युच्यते, वाक्यैकवाक्यता न। इत्युक्ते वाक्यं यद्यपि वाक्ये एव लक्षणा क्रियते, परन्तु वाक्यम् इदानीं पदस्थानीयं जातम्। यतोहि पदार्थः खलु बोध्यते। एकः प्राशस्त्यरूपः पदार्थो बोध्यते इति कृत्वा पदेन बोधनीयं कार्यं वाक्येन क्रियते।
यदा किं भवति एकस्य बहुकालपर्यन्तं स्तुतिं करोति बहूनि वाक्यानि कृतानि प्रयुक्तानि परन्तु अन्ततो गत्वा तात्पर्यं किम् अयं पुरुषः प्रशस्तः इत्यत्र तात्पर्यम् इत्युच्यते तर्हि एकेन पदेन बोधनीयं कार्यं बहुभिर्वाक्यैः बोध्यते इति स्थितिः तस्मात् पदार्थ एव अन्ततो गत्वा उपस्थाप्यते अर्थवादवाक्यैः इति कृत्वा पदैकवाक्यता इति व्यवहारः स्वार्थमात्रपरत्वे अनर्थक्यप्रसङ्गात् इति स्वार्थमात्रं यदि प्रतिपादयति तर्हि व्यर्थं स्यात् आम्नायस्य हि क्रियार्थत्वात् आम्नायस्य क्रियार्थत्वात् अनर्थक्यम् अतदर्थानाम् इति अर्थवादाधिकरणे पूर्वपक्षसूत्रम् तत्र क्रियाप्रतिपादकानां वेदवाक्यानां कर्मकाण्डवाक्यानां यदि क्रियायां तात्पर्यं नोच्यते तर्हि वैयर्थ्यं भवति न च इष्टापत्तिः वैयर्थ्यं भवतु कस्यचित् वाक्यस्य इति वक्तुं न शक्यते स्वाध्यायोऽध्येतव्यः इत्यध्ययन विधिना सकलवेदाध्ययनं कर्तव्यम् इति बोधयता सर्ववेदस्य प्रयोजनवदर्थपर्यवसायित्वं सूचयता उपात्तत्वेन अनर्थक्यानुपपत्ति सूचयता अर्थवादवाक्यानामपि उपात्तत्वेन इत्यर्थः अर्थवादवाक्यमपि अध्येतया चोदितं स्वाध्यायः अध्येतव्यः इत्युक्ते स्वाध्यायान्तर्गतानामपि अर्थवादानामपि अध्येयत्वं प्राप्तं तर्हि अध्येयानां तेषामपि प्रयोजनवदर्थपर्यवसायित्वं वक्तव्यं यतोहि स्वाध्यायोऽध्येतव्यः इति विधिवाक्यस्य कथमर्थो वर्णितः स्वाध्यायाध्ययनेन प्रयोजनवदर्थज्ञानं भावयेत् इति प्रयोजनवदर्थपर्यवसायित्वं तस्मात् वक्तव्यं तस्मात् यथा अर्थे वर्ण्यमाने सति प्रयोजनं सिद्ध्यति तथा अर्थो वर्णनीयः इति कृत्वा प्राशस्त्यलक्षणां कृत्वा विधिवाक्येन सह एकवाक्यता सम्पाद्यते इति स च द्विधः विधिशेषो निषेधशेषश्च अर्थवादः द्विधः तत्र वायव्यं श्वेतमालभेद भूतिकामः इत्यादि विधिशेषस्य वायुर्वै क्षेपिष्ठा देवता इत्यादेः विधेयार्थप्राशस्त्यबोधकतया अर्थवत्वम् इति वायुः क्षिप्रगामिनी देवता इत्युच्यते वायुः क्षिप्रगामिनी देवता भवति इति उच्यते तद् किमर्थम् अस्माकम् उपयुज्यते वायुः क्षिप्रगामिनी देवता भवतु तेन अस्माकं किम् इति प्रश्नः अवतरति तदानीम् अस्तु तादृशक्षिप्रगामिनी देवता अत्र उद्देश्यभूता अस्ति इत्येतत् बोधनद्वारा तादृशदेवताकस्य अस्य कर्मणः वायव्यं श्वेतमालभेद इति विहितस्य कर्मणः प्राशस्त्यं लभ्यते तस्मात् विधेयकर्म प्राशस्त्यपर्यन्तम् अर्थं स्वीकृत्य तेषां वाक्यानां सार्थक्यं सम्पाद्यते इति बर्हिषि रजतं न देयम् इत्यादि निषेधशेषस्य इत्यादि निषेधवाक्यं वर्तते तस्य यागे रजतदानं न कर्तव्यमिति रजतदानस्य निषेधः कृतः तदानीं निषिद्धस्य रजतस्य निन्दा क्रियते सोरोदीत् यदरोदीत् तद्रुद्रस्य रुद्रत्वम् इत्यादि वाक्यसन्दर्भे तत्र अग्निदेवस्य विषये काचन कथा तत्र आख्यायिकारूपेण आगच्छति इत्युक्ते अर्थवादवाक्यं नाम किञ्चित् एकमेव वाक्यमित्यपि न स्यात् कदाचित् कश्चन कथा सन्दर्भोऽपि आगच्छति अग्निः इति कश्चन देवः इन्द्रादीनां तत्र ये पशवः तेषां चौर्यं कृतवान् इन्द्रादिदेवाः अग्निदेवस्य ग्रहणं कृत्वा ताडनं कृतवन्तः तद् ताडनवशात् अग्निदेवस्य रोदनमागतं रोदनकाले अश्रूणि आगतानि अश्रूणि रजतरूपेण परिणतानि इत्यादि काचन कथा उच्यते इमां कथां श्रावयित्वा अस्माकं को लाभः किमपि उच्यते तावदेव तत्र तात्पर्यं किमपि नास्ति तात्पर्यं कुत्र इत्युक्ते एतत् रजतं न देयं रजतम् अप्रशस्तम् इत्यत्र तात्पर्यम् एतावन्मात्रेण तानि वाक्यानि विरतार्थानि भवन्ति इति स्थितिः तत्र जपोपयोगित्वमस्ति अदृष्टार्थत्वं तदन्यत् परन्तु अर्थचिन्तायां किं प्रयोजनम् इत्युक्ते तात्पर्यम् एतावदेव भवति अदृष्टार्थत्वं तु यथा सर्वेषां वेदवाक्यानां तथा अस्यापि भवितुमर्हति एवम् अत्र रुद्रः इत्युक्ते अग्निरिति वा इत्युक्ते सत्यम् अत्र अग्निदेवस्यैव रुद्रः इति नाम एवम् अग्निदेव एव तत्र कथायाम् आगतः एवं निन्दितत्वबोधकतया अर्थवत्वं सार्थक्यं भवति इति एवं पुराणकथानामपि गतिः चिन्तनीया इति तत्र सूचितं भवति अर्थवादरूपेण बहुत्र कथाः नेयाः भवन्ति इत्यवगन्तव्यम् न च प्राशस्त्यादिबोधकस्य बोधस्य निष्प्रयोजनत्वेन न अर्थवादस्य अर्थवत्वमिति वाच्यते प्राशस्त्यबोधोऽपि निष्प्रयोजनः खलु प्राशस्त्यबोधः निन्दितत्वबोधः तस्य किं प्रयोजनम् इत्युक्ते आलस्यादिवशात् अप्रवर्तमानस्य पुंसः
प्रवृत्त्यादिजनकत्वेन तद्बोधस्य उपयोगादिति कस्यचित् पुरुषस्य तत्र उपयोगो भवति। सर्वेषां तत्र अर्थवादवाक्यम् अपेक्षते इति नास्ति, कस्यचित् पुरुषस्य भवति किल, तावता तत्र सार्थक्यं जातं। कश्चित् पुरुषः ततः उपयोगं लभते चेत् वाक्यस्य सार्थक्यम् आगतं, तावदेव पर्याप्तं। स पुनस्त्रेधा, अर्थवादः पुनः त्रेधा। विरोधे गुणवाद स्यात्, अनुवादो अवधारिते, भूतार्थवादस्तद्धानाद् अर्थवादस्त्रिधा मतः इति। तत्र गुणवादः, अनुवादः, भूतार्थवादः इति त्रिविधः अर्थवादो भवति। अस्य अर्थः प्रमाणान्तरविरोधे सति अर्थवादः गुणवादः। तत्र प्रथमतः अहं वदामि, मानान्तरविरुद्धार्थप्रतिपादकम् अर्थवादवाक्यं गुणवादः इत्युच्यते। मानान्तरविरुद्धस्य विषयस्य प्रतिपादकं यद्वाक्यं सः गुणवादः इत्युच्यते। आदित्यो यूपः इति वाक्यं तस्य उदाहरणं। यूपस्य स्तुतिं करोति एकं वाक्यम्, अयं यूपः आदित्य एव इति। लोकेपि उच्यते खलु, अयम् इन्द्रः चन्द्रः इति स्तुतिं करोति। तद्वत् अयम् आदित्यः, अयं यूपः आदित्य एव इत्युच्यते। यूपस्तु आदित्यो न इति अस्माकं स्पष्टं ज्ञायते, प्रत्यक्षविरोधो भवति। एवञ्च प्रत्यक्षविरुद्धस्यापि अर्थस्य तत्र प्राशस्त्यबोधकत्वेन उल्लेखः क्रियते अर्थवादवाक्येन। तादृशम् अर्थवादवाक्यं गुणवादः इत्युच्यते। गुणवादस्तु इति सूत्रमेव भवति, जैमिनीयं सूत्रम्। यूप आदित्याभेदस्य प्रत्यक्षबाधितत्वात् आदित्यवद् उज्ज्वलत्व गुणयोगेन गुणः अनेन लक्षणया प्रतिपाद्यते। आदित्यवद् उज्ज्वलः इत्यर्थः। आदित्यः यथा उज्ज्वलो भवति, तस्मात् अयं यूपोऽपि यागशालायां स्थितः अत्यन्तं जाज्वल्यमानः इत्युक्त्वा यूपस्य स्तुतिं करोति। कुत्र उपयोगः इत्युक्ते यूपे पशुं बध्नाति इत्यादि विधिवाक्ये तस्य उपयोगः। एवं रीत्या अनेकानि वाक्यानि। अनन्तरं गुणवादस्य स्थितिः ईदृशी। अनन्तरं प्रमाणान्तर अवगतार्थबोधकः अर्थवादः अनुवादः। अनुवादः इत्युच्यते। प्रमाणान्तरेण अवगतस्य कस्यचित् अर्थस्य अनुवादः क्रियते कुत्रचित्। यथा अग्निर्हिमस्य भेषजम् इति। अग्निः हिमस्य भेषजं, हिमस्य निवर्तकम् इत्यर्थः। भेषजं नाम रोगस्य निवर्तकं खलु भेषजम् इत्युच्यते। हिमस्य निवर्तकम् अग्निः भवति, अग्निः हिमस्य निवर्तको भवति इति। अयं च लोकसिद्धो विषयः। तर्हि किमर्थं वेदेन उच्यते इत्युक्ते कस्यचित् विधेः अयम् अर्थवादो भवितुमर्हति। तत्रैव तस्य तात्पर्यं। हिमविरोधित्वस्य अग्नौ प्रत्यक्षावगतत्वात् अयम् अनुवादः इत्युच्यते। तत्र विधिवाक्ये सर्वत्र कश्चिदंशः अनूद्यः भवति। तस्मिन् अंशे अनुवादत्वम् अवश्यं भवति। यतः किञ्चित् अनूद्य अन्यत् किञ्चित् विधीयते। तत्र अनुवादांशः इति कश्चन भवति, सर्वस्मिन्नपि वाक्ये भवति। परन्तु तत्र विधेयांशोऽपि कश्चन भवति खलु। यदा कश्चित् अंशः विधेयांशो भवति तर्हि तत् विधिवाक्यम् इत्येव उच्यते। यदा तु कश्चिदपि अंशः तत्र विधेयांशो न भवति, मानान्तरेण अज्ञातः कश्चिदपि अंशो न भवति, तर्हि तद् वाक्यं विधिवाक्यम् इति वक्तुं न शक्यते, किन्तु अनुवादरूपम् अर्थवादवाक्यम् इत्युच्यते। तस्मात् एतादृशम् अनुवादरूपम् अर्थवादं वाक्यं भवति। अनन्तरम् अन्यः तृतीयप्रकारः प्रमाणान्तरविरोधि तत्प्राप्तिरहित अर्थबोधको अर्थवादः भूतार्थवादः इति। इत्युक्ते अर्थवादवाक्येन उच्यमानस्य अर्थस्य प्रमाणान्तरेण प्राप्तिरपि नास्ति, प्रमाणान्तरेण विरोधोऽपि नास्ति, तादृशं वाक्यं भूतार्थवादः इति। तर्हि समीचीनमिदं वाक्यम् इति चिन्तयितुं शक्यते। प्रमाणान्तरेण बाधोऽपि नास्ति, प्रमाणान्तरेण प्राप्तिरपि नास्ति इत्युक्ते अस्मात् वाक्यादेव इदम् अवगन्तव्यमिति खलु आयाति। तर्हि किमर्थम् अर्थवादवाक्यं विधिवाक्यमित्येव भवतु इति चिन्ता कर्तुं शक्यते। तद्विषये आगच्छामि। इदानीम् उदाहरणं किमस्ति, इन्द्रो वृत्राय वज्रम् उदयच्छत् इति वाक्यं भवति। इन्द्रः वृत्राय वज्रम् उदयच्छत् इति उच्यते देवताविषये। इदं सर्वेषाम् अनुवादानाम् अर्थवादत्वम् अस्ति वा इति प्रश्नः क्रियते। तदेव मया उक्तं, विधिवाक्ये अनुवादांशः इति कश्चन भवति, सः अर्थवादः इति नोच्यते। विधिवाक्यघटकः कश्चन अनुवादांशः भवति, तस्य अर्थवादत्वं नोच्यते। परन्तु यत्र किञ्चित् वाक्यं तेन प्रतिपाद्यमानः सर्वोऽप्यंशः मानान्तरेण प्राप्तो भवति, तर्हि सः अर्थवादः इत्येव उच्यते। पश्यन्तु,
दधुना जुहोति इति विधिवाक्यमस्ति। अस्मिन् विधिवाक्ये होमः मानान्तरेण प्राप्तः अनुवाद्यः, होमांशे अनुवाद्यत्वमस्ति, एवञ्च जुहोतिः तत्र अनुवादकः। परन्तु इदं वाक्यम् अर्थवादवाक्यम् इति नोच्यते, कुतः दधि विधीयते किल। परन्तु अग्निर्हिमस्य भेषजम् इति वाक्यं समाप्तं, तत्र कश्चिदंशः न विधीयते, नूतनतया न बोध्यते, तस्मात् सः अर्थवादः अनुवादरूपः अर्थवादः इति उच्यते। इदानीं तृतीयप्रकारः इन्द्रो वृत्राय वज्रम् उदयच्छत इति। इन्द्रः वृत्राय वज्रं न उदयच्छत इति केनापि मानान्तरेण प्राप्तं वा? नास्ति। तर्हि मानान्तरेण बाधो नास्ति, तत्र मानान्तरेण प्राप्तिरपि नास्ति, मानान्तरेण बाधोऽपि नास्ति। तर्हि अस्मात् वाक्यादेव इदम् अवगम्यते इति स्थिते इदं भूतार्थवादः इति उच्यते। अयं भूतार्थवादः तर्हि अर्थवादः इति किमर्थम् उच्यते? विधिवाक्यमित्येव उच्यताम्। अस्मादेव वाक्यात् अयं नूतनः विषयः ज्ञायते खलु इत्युक्ते तथा न, तस्य प्रयोजनं नास्ति। यदा प्रयोजनं भवति तदा अर्थवादत्वं नापेक्षते। पश्यन्तु, वेदान्तवाक्यानि आदाय वयं यदा चिन्तयामः, वेदान्तवाक्यानि प्रायेण भूतार्थवादरूपाणि इति मीमांसकाः कथयेयुः, मीमांसकवेदान्तिनः तथा कथयेयुः। परन्तु वेदान्तशास्त्रे तद् विधिवाक्यम् इति व्यवहारः अस्ति। सत्यं ज्ञानम् अनन्तं ब्रह्म इति विधिः इति ब्रह्मस्वरूपं विधीयते इति कुत्रचित् लिख्यते। तत्त्वमसि इति तु जीवब्रह्मैक्यं विधीयते इति व्यवहारो भवति। तत्र केनाभिप्रायेण विधित्वम् इति चिन्तयितुं शक्यते। तत्र पश्यन्तु, वेदान्तशास्त्रमर्यादया यदा वयं पश्यामः तदानीम् अयं विषयः मानान्तरेण अज्ञातः, मानान्तरेण अबाधितः कश्चन अंशः नूतनतया बोध्यते, जीवब्रह्मैक्यं तत्त्वमसि इति वाक्येन। तत्र जीवब्रह्मैक्यं विधीयते इति लिखितुं शक्यते। तत्र विधीयते इत्यस्य कोऽर्थः? अज्ञातं प्रयोजनवत् किञ्चित् ज्ञाप्यते इत्यर्थः। प्रयोजनवान् कश्चन अज्ञातो विषयः ज्ञाप्यते, तर्हि विधिः इति व्यवहारः सम्भवति। यद्यपि तत्र प्रवर्तनात्मकं विधित्वं नास्ति, प्रवर्तना प्रतीयते इति न। इदं प्रवर्तनारूपं प्रवर्तकं वाक्यम् इति यद्यपि नोच्यते। भाष्यकारैः भगवत्पादाचार्यैः लिखितं जिज्ञासाधिकरणे, या हि चोदना धर्मे प्रमाणं सा स्वविषये नियुञ्जाना एव पुरुषम् अवबोधयति, ब्रह्मचोदना तु पुरुषम् अवबोधयत्येव केवलं न नियोजयति इति। इदं ब्रह्मचोदनायाः धर्मचोदनायाश्च वैलक्षण्यं। धर्मचोदनायां किं भवति? तत्र अज्ञातांशं बोधयति तावन्मात्रं न, तत् कर्तुं प्रेरयति, प्रेरणा प्रतीयते। एवञ्च विधेर्व्यापारद्वयं मया बहुवारम् उक्तम्, अनुष्ठापकत्वम् अज्ञातार्थज्ञापकत्वं च। एतदुभयं भवति कर्मविधिषु। वेदान्तवाक्येषु उभयं नास्ति, एकं भवति। अज्ञातार्थज्ञापकत्वमात्रेणापि तत्र विधित्वव्यवहारः इष्यते। परन्तु अज्ञातार्थज्ञापकत्वमात्रेण विधित्वव्यवहारः नेष्यते। तत्र कश्चन अंशः योजनीयः। प्रयोजनवान् अज्ञातार्थः यत्र बोध्यते तत्र विधित्वव्यवहारः अस्ति। पुनः वदामि, प्रयोजनवान् अज्ञातार्थः मानान्तरेण अबाधितश्च यः अर्थः बोध्यते तत्र विधित्वव्यवहारः अस्ति। यथा तत्त्वमसि इत्यत्र वेदान्तवाक्ये विधित्वव्यवहारः, जीवब्रह्मैक्यं विधीयते इति। इदं च जीवब्रह्मैक्यं यादृशं जीवब्रह्मैक्यं तत्र विवक्षितं तादृशं जीवब्रह्मैक्यं तु न प्रमाणान्तरविरुद्धं। तत्र प्रमाणान्तरविरोधादिकं वयं परिहरामः। एवञ्च प्रमाणान्तरविरुद्धं न इदं, प्रमाणान्तर अविरुद्धत्वमस्ति, प्रमाणान्तरेण अज्ञातत्वमस्ति, प्रयोजनवत्वं च वर्तते। एवञ्च प्रयोजनवत्वं यदि भवति तर्हि तत्र विधिवाक्यत्वव्यवहारः कर्तुं शक्यते। केनाभिप्रायेण? प्रवर्तकं वचनमित्यभिप्रायेण न, किन्तु अज्ञातार्थज्ञापकं वचनम् इत्यभिप्रायेण विधित्वव्यवहारः इष्यते। कर्मविधिवाक्येषु तु उभयरीत्यापि विधित्वव्यवहारः इष्यते। उभयरीत्या नाम अज्ञातार्थज्ञापकत्वेन प्रवर्तकत्वेन च। इदानीम् इन्द्रो वृत्राय वज्रमुदयच्छत इति वाक्यस्य कीदृशी गतिः इत्युक्ते, तत्र यद्यपि अज्ञातार्थज्ञापकत्वमस्ति, मानान्तरेण अविरुद्धार्थज्ञापकत्वं च वर्तते, परन्तु प्रयोजनवदर्थज्ञापकत्वं नास्ति। इन्द्रः वृत्राय वज्रं स्वीकृतवान्, वज्रं प्रेषितवान्, तेन किम् अस्माकं किं प्रयोजनं तेन तद् ज्ञात्वा इत्यत्र स्वार्थबोधे समाप्तिर्नास्ति।
यतोहि प्रयोजनं न लभ्यते, अस्य उपदेशस्य उपयोगो न लभ्यते। तस्मात् किं कर्तव्यम्, अस्य विधित्वव्यवहारो नेष्यते, किन्तु अर्थवादत्वमेव विधिवाक्येन सह एकवाक्यता कर्तव्या इति उपदिश्यते। एतावता अर्थवादवाक्यं विचारं समापयामि। एवञ्च यजेतस्वर्गकामः इत्यादि निखिलवेदस्य साक्षात् परम्परया वा यागादिधर्मप्रतिपादकत्वं सिद्धम्। एवं रीत्या विचार्यमाणे एतत् सिद्धं भवति। स्वयं धर्मो यदुद्दिश्य विहितः तदुद्देशेन क्रियमाणस्तद्धेतुः, ईश्वरार्पणबुद्ध्या क्रियमाणस्तु निःश्रेयसहेतुः। न च तदर्पणबुद्ध्या अनुष्ठाने प्रमाणाभावः। यत् करोषि यदश्नासि यज्जुहोषि ददासि यत् तपस्यसि कौन्तेय तत् कुरुष्व मदर्पणम् इति भगवद्गीता स्मृतेरेव प्रमाणत्वात्। स्मृतेरेव प्रमाणत्वात् इत्युक्ते स्मृतेरपि प्रमाणत्वात् इति वक्तव्यम्। श्रुतिरप्यस्ति तमेतं वेदानुवचनेन ब्राह्मणा विविदिशन्ति यज्ञेन दानेन तपसा अनाशकेन इति वाक्यं वर्तते। श्रुतिवाक्यं वेदान्तवाक्यं भवति। यज्ञेन इत्युक्तं, यज्ञशब्देन प्रसिद्धाः एव इमे एव यज्ञाः तत्र चित्तशुद्ध्यर्थमपि कर्तुं विधीयन्ते इति वर्तते। तस्मात् श्रुतिस्मृतिसिद्धमिदम् उभयविधम् अनुष्ठानम् इति अस्माभिः निश्चेतुं शक्यते। स्मृतिचरणे तत् प्रामाण्यस्य श्रुतिमूलकत्वेन व्यवस्थापनात्। स्मृतिचरणे नाम स्मृतिपादे स्मृतिशिष्टाचारादीनां प्रामाण्य व्यवस्थापनार्थं यः पादः आरब्धः तत्र तत् प्रामाण्यस्य स्मृतीनां प्रामाण्यस्य व्यवस्थापितत्वात् इति शिवम् इति। बालानां सुखबोधाय भास्करेण सुमेधसा रचितोऽयं समासेन जैमिनीयार्थसंग्रहः इति अन्तिमश्लोकः। तत्र अन्तिमग्रन्थभागस्य अभिप्रायस्तु मया आरम्भदिने एव उक्तः इति कृत्वा पुनः चर्वितचर्वणं न क्रियते। एवञ्च अन्तिमं श्लोकं पठित्वा इति श्री महामहोपाध्याय लौगाक्षिभास्कर विरचित पूर्वमीमांसार्थसंग्रह नामकं प्रकरणं समाप्तिमगात् इति इदानीं ग्रन्थं समापयामि। अवशिष्टेन कालेन किञ्चित् अन्येपि केचन अंशाः प्रसङ्गात् यथाकालं निरूपयामि। इदानीं किञ्चिदिव वेदान्तवासनया ग्रन्थः अयं परिसमापितः इति दृश्यते। इदं सम्भवति वा न वा, मीमांसकाः वेदान्तविरोधिनः इति खलु प्रसिद्धिरस्ति इति अनेके अंशाः वेदान्तविरुद्धाः मीमांसायां निरूप्यन्ते इति वर्तते। बहूनाम् आशंका वर्तते। तस्मात् तद्विषये किञ्चित् वक्तव्यमस्ति। वस्तुगत्या विचार्यमाणे अनेके अंशाः मीमांसकैः येनाभिप्रायेण उक्ताः तद् भिन्नाभिप्रायेण लोके प्रचारं गताः सन्ति। तत्र सूक्ष्माभिप्रायस्तु बहुभिः न ज्ञातः। तस्मात् तादृशान् कांश्चन अंशान् अहम् इदानीं निर्दिशामि। सर्वं वक्तुम् अवकाशो नास्ति। एकं तु मीमांसकैः शब्द एव देवता इति स्वीकृतं। शब्दापेक्षया अन्या देवता नाङ्गीक्रियते इति मीमांसकैः उक्तम् इति। एतत् सत्यं। तस्य कः अभिप्रायः इति तु अवगन्तव्यम्। शब्द एव देवता इति कथनस्य अभिप्रायः, इन्द्रादयः ये स्वर्गस्थाः दिवौकसः देवाः उच्यन्ते ते शब्दस्वरूपाः इति अभिप्रायस्तु न। तत् केनापि न वक्तुं शक्यते। यदि तथा मीमांसकैरभिप्रेतं स्यात् तर्हि यागादीनाम् अनुष्ठानेन लोकान्तरे स्वर्गादिफलभोगो भवति इति कथनस्य किं प्रयोजनं स्यात्? ते शब्दस्वरूपं प्राप्नुवन्ति वा? तथा अभिप्रायो नास्ति एव। अपि च देवानां दिवौकसाम् अधिकारो भवति न वा इति विचारणकाले भगवता जैमिनिना कथं देवानाम् अधिकारो नास्ति इति कथं निरूपितम् इत्युक्ते न देवानां देवतान्तराभावात् इति सूत्रं कृतम्। इन्द्रादयः देवाः इन्द्रादीनेव उद्दिश्य कथं द्रव्यं त्यक्तुं प्रभवन्ति? न प्रभवन्ति। तस्मात् देवानाम् अधिकारो नास्ति इति सूत्रार्थः। इत्युक्ते ऐन्द्रदेवताके कर्मणि इन्द्रस्य अधिकारो न भवति। यतोहि इन्द्राय स्वाहा इन्द्राय इदं नमः इति इन्द्र एव कथं स्वयं त्यागं कुर्यात्? तस्मात् अधिकारो नास्ति इति कथयतः जैमिनेः कः अभिप्रायः स्यात्? शब्दात्मकाः देवाः इति अभिप्रायो भवति वा? तर्हि यदि शब्दात्मकाः देवाः तर्हि शब्दात्मकत्वात् तेषां शरीरं नास्ति, तस्मात् तेषाम् अधिकारो नास्ति इति खलु वक्तव्यम्। अतः दिवौकसां शरीरं नास्ति इति वा शब्दात्मकत्वमेव वा इत्यादि अभिप्रायः मीमांसकानां नास्ति। कः तर्हि शब्ददेवतावादस्य आशयः इति चेत् तत्र
कर्माङ्गभूता देवता इति या उच्यते तस्याः देवतायाः शब्दवाचक शब्द एव कर्मणि उपयुज्यते इत्यभिप्रायः। सम्यक् अवगच्छन्तु। यागरूपे कर्मणि उद्देशनक्रिया इति काचन अस्ति खलु। देवतोद्देशनम् इति किञ्चित् अस्ति खलु। उद्देशनम् उद्देश्यं न, उद्देश्यम् इति तु अन्यः अर्थः, उद्देश्यत्वम् इत्युक्ते अन्यः अर्थः। इदं तु उद्देशनम् इति काचन क्रिया। उद्देश्य विधेयभावः इत्यत्र उद्देश्यम् इति एकः शब्दः उच्यते, सः अन्यः शब्दः, तस्य अर्थः अन्यः। मानान्तरेण प्राप्तस्य विधिनिरूपितया निर्देश्यत्वम् उद्देश्यत्वम् इति। विधेयनिरूपितया विधेयतानिरूपितत्वेन रूपेण निर्देश्यत्वम् उद्देश्यत्वम् इति तदन्यत्। इदं तु तद् न। देवतोद्देशेन द्रव्यत्यागः इत्यत्र उद्देशनम् इति काचन क्रिया। किं नाम उद्देशनं? चतुर्थ्यन्तदेवतावाचकशब्दोच्चारणम् इत्युक्तम्। तर्हि उच्चारणक्रियायां कर्मत्वेन कर्मकारकत्वेन अपेक्षितपदार्थः कः? शब्दः खलु भवति। शब्दः खलु अस्माकं कर्मणि अपेक्षते। तस्य अर्थो नास्ति इति न, अर्थः अस्तु वा, अर्थः अस्तु वा, चेतनो वा यथा सम्भवं कश्चिदिह अङ्गीक्रियते एव इति खण्डदेवाचार्याणां पङ्क्तिरेव अस्ति। एवञ्च अर्थो नास्ति। यदि अर्थ एव न स्यात् तर्हि प्रातिपदिकसंज्ञा एव कथं? शब्दस्य प्रातिपदिकसंज्ञा अपेक्षते खलु। अर्थवत् सूत्रेण प्रातिपदिकसंज्ञा कर्तव्या चेत् अर्थ एव नास्ति कथं भवति? प्रातिपदिकत्वमेव न स्यात्, तस्मात् सुबुक्त्वं न स्यात्। तस्मात् अर्थो नास्ति इति अभिप्रायो नास्ति मीमांसकानां। किन्तु कः अभिप्रायः? यागक्रियायाम् उच्चारण चतुर्थ्यन्तपदोच्चारणम् इति किञ्चित् उद्देशनक्रिया इति वर्तते, तत्र शब्दस्यैव कर्मत्वेन अन्वयः इति अभिप्रायः। तेन अभिप्रायेण शब्ददेवता इति वादः कश्चन अस्ति। एतावदेव अस्मिन् विषये इदानीं वदामि। अनन्तरं केचन प्रचारं कुर्वन्ति मीमांसकमते मोक्षो नास्ति, मोक्षो नाङ्गीक्रियते, स्वर्ग एव तेषां मोक्षः इति। एतदपि कुत्रापि नोक्तम्। वस्तुगत्या सूत्रेषु कुत्रापि मोक्षादिविचाराः न भवन्ति। अन्यदार्शनिकैः यत् किञ्चित् चिन्त्यते तत्सम्बन्धिविषयाः सूत्रकारेण न स्पृश्यन्ते। तत् मीमांसायाः असाधारणं प्रमेयमपि न भवति। तत्र मीमांसकास्तु पश्चात् ये चिन्तकाः भवन्ति ते तस्मिन् विषये किञ्चित् दर्शनान्तर समकक्ष्यत्वम् अस्माकमपि भवतु इति कृत्वा मीमांसकानां मोक्षवादः इति किञ्चित् निरूप्यते, तावदेव। सूत्रकारस्तु अस्मिन् विषये उदासीनः। कुतः इत्युक्ते सूत्रकारस्तु तदर्थं न प्रवृत्तः। यथा वैयाकरणानां मते मोक्षः कः इति पृष्टे सूत्रकारः किमपि वदति वा? किमर्थं वक्तव्यमिति? तेन शास्त्रस्य न्यूनता का भवति? कापि न्यूनता नास्ति, यतः सूत्रकारः तदर्थं न प्रवृत्तः। एवमेव जैमिनीयमीमांसा कर्मविधिनिरूपणाय प्रवृत्ता। तत्र मोक्षविषये किमपि नोच्यते इति कृत्वा मोक्षविषये विरोधो वर्तते इति अभिप्रायो न। सूत्रकारेण मोक्षशब्दो न प्रयुक्तः इत्येव, मोक्षविषये किमपि नोच्यते। अन्याभिप्रायेण कुत्रचित् मोक्षः इति उक्तं स्यात्। इदानीम् अस्माभिः दर्शनेषु मोक्षः इति यस्मिन् अर्थे उच्यते तस्मिन् अर्थे नास्ति। एवञ्च तद्वशात् कैश्चित् कल्पितं मीमांसकानां स्वर्ग एव मोक्षः इति, तथा नास्ति। मीमांसकैः यदि मोक्षविषये किञ्चित् वक्तव्यं तर्हि अवश्यं कुमारभट्टैः तत्र किञ्चित् उक्तमस्ति। कथम् उक्तम् इत्युक्ते मोक्षार्थी न प्रवर्तेत तत्र काम्यनिषिद्धयोः इत्यादिना काश्चन कारिकाः भवन्ति। तत्र काम्यनिषिद्धयोः वर्जनं कृत्वा नित्यनैमित्तिकयोः अनुष्ठानं कर्तव्यं। तच्च कथं कर्तव्यम् इत्युक्ते रागद्वेषादिकं विना कर्तव्यं। रागपूर्वकं काम्यकर्म न कर्तव्यं, द्वेषपूर्वकं निषिद्धं कर्म न कर्तव्यम्। एवञ्च काम्यनिषिद्धयोः अकरणेन तत्प्रयुक्तं पुण्यं वा पापं वा न भवति इति कृत्वा ऊर्ध्वलोकेषु वा अधोलोकेषु वा पुण्यलोकेषु वा पापलोकेषु वा शरीरान्तरं न आरभ्यते। इदानीं विद्यमानं च पुण्यपापादिकं भोगेनैव क्षीयते। अवशिष्टस्य शरीरान्तरारम्भकस्य कर्मण एव अभावात् इतः परं शरीरं नैव भविष्यति इति कृत्वा अयत्नसिद्धं कैवल्यम् इति वर्तते। आत्मज्ञानस्य तर्हि कुत्र उपयोगः इत्युक्ते आत्मज्ञानं नाम कीदृशम् आत्मज्ञानं? शरीरातिरिक्त आत्मज्ञानं, तावदेव। शरीरातिरिक्तः आत्मा वर्तते इति ज्ञानं तत् यज्ञे उपयुज्यते। एवमेव वैराग्यादिपूर्वकं यस्य तु लोके अनुवृत्तीच्छा नास्ति स तु विरक्त एव भवति, स तु स्वयमेव निषिद्धकाम्ययोः न प्रवर्तते। तावन्मात्रेण तस्य पुण्यपापादिकं नास्ति, शरीरान्तरं न भवति। विद्यमानानां कर्मणां एकेन जन्मना वा अनेकजन्मना वा भोगेन क्षयो भवति।
मोक्षो भवति इति मीमांसकानां मोक्षवादः। एवञ्च मोक्षो नाम कः इत्युक्ते शरीरान्तर अनारम्भ एव दुःखनिवृत्तिः इति भवतु नैयायिकैरुच्यमानरीत्या दुःखस्य आत्यन्तिकनिवृत्तिः। शास्त्रदीपिकायां प्रपञ्चसम्बन्धविलयो मोक्षः इत्युक्तम्। प्रपञ्चविलयः मोक्षः इति वेदान्तिनो वदन्ति। प्रपञ्चस्य अविद्याकार्यत्वात् तदस्माभिर्नाङ्गीक्रियते, किन्तु प्रपञ्चसम्बन्धविलयो मोक्षः इत्युक्तम्। एवञ्च स्वर्गो मोक्षः इत्यादिकं केनापि नोक्तमस्ति। स्वर्गस्तु क्षयिष्णुः इति को वा न जानाति। सर्वेपि मोक्षवादिनः नित्यं मोक्षमिच्छन्ति इति खलु स्थितिः। तस्मात् नित्यः मोक्षो इति वक्तव्यः। संसारनिवृत्तिरूप एव सः, स तु प्रसङ्गात् व्युत्पादितो वर्तते। एतादृशविषये वेदान्तविरोधः कश्चन अस्ति चेत् अस्तु नाम, को वा नास्ति इति तत्र किमर्थं परिहर्तव्यं। वेदान्तिनस्तु खण्डयन्तु। अग्रे भगवत्पादाचार्याः इमं वादं खण्डयन्ति। अयं वादः ऐकभविकमोक्षवादः इत्युच्यते। ऐकभविकमोक्षवादः, अस्य खण्डनं बहुत्र भगवत्पादाचार्यैः कृतं। तैत्तिरीये भाष्ये कृतं, गीताभाष्ये अन्ते वर्तते, तदपि अस्ति। सर्वधर्मान् परित्यज्य इति तत्रत्य पदार्थविवरणानन्तरम् अयं मीमांसकपक्षः इति रीत्या अस्य निरूपणं कृतमस्ति, अस्य खण्डनं कृतमस्ति। तत् ये इच्छन्ति ते पश्यन्तु नाम। अनन्तरं ईश्वरो नास्ति इति मीमांसकानां मतम् इति प्रसिद्धमस्ति। तत्रापि किञ्चित् वक्तव्यम्। ईश्वरो नास्ति इत्युक्ते यद्यपि बौद्धैः सह कथनवादकाले ईश्वरो नास्ति, सर्वज्ञो नास्ति इति कुमारलभट्टैः निराकरणं क्रियते। तस्य तात्पर्यं कुत्र इति तु तत्र न ज्ञातुं शक्यते। वयं तु ग्रन्थस्य एकदेशं पश्यामः इति कृत्वा समग्रः तस्य अन्ततो गत्वा सूक्ष्माभिप्रायस्तु कदाचित् अस्माकं तिरोहितो भवति। बहुत्र कुमारलभट्टैः ईश्वर अङ्गीकारविषये बहुत्र इत्युक्ते ये जिज्ञासन्ते तैः ग्रहैकत्वाधिकरणं व्याकरणाधिकरणम् एतदधिकरणद्वयं ये ते द्रष्टुमर्हन्ति। तत्र ईश्वराङ्गीकारविषये अनेके अंशाः तैः निरूपिताः। अनेके अंशाः ब्रह्मलोकविषये, उपासनायाः फलविषये, अवान्तररीत्या अनेके अंशाः सर्वैः द्रष्टव्यं। तत् तन्त्रवार्तिके व्याकरणाधिकरणम् इत्यधिकरणं भवति प्रथमाध्याये, कुत्र तृतीयपादे। इदं तु द्वितीयाध्याये भवति, तृतीयाध्याये ग्रहैकत्वाधिकरणं भवति प्रथमपादे। तत्र पश्यन्तु अनेके अंशाः ईश्वराङ्गीकारविषये उक्ताः भवन्ति। तर्हि केवलं बौद्धैः सह कलहकाले बौद्धस्तु बुद्धस्य सर्वज्ञत्वं मन्यते, सर्वज्ञः कश्चित् पुरुषो भवितुमर्हति इत्येतत् युक्त्या निरूपयितुं न शक्यते इति निरूपणे केवलं तत्र तात्पर्यं। केषां तात्पर्यं? कुमारलभट्टस्य तात्पर्यम्। ईश्वरो नास्ति इत्यत्र साक्षात् तत्र तात्पर्यं नास्ति इति वयम् आलोचयितुं शक्नुमः। मानमेयोदयग्रन्थेपि ईश्वरनिराकरणं कृत्वा तस्य उपसंहारवाक्यम् एवं भवति, तेन तार्किकेश्वरः निरस्तः इति। कोऽयं तार्किकेश्वरः? केवलेन तर्केण उल्लिख्यमानः ईश्वरस्वरूपं तत् ते केवलेन तर्केण न निरूपयितुं शक्यते इत्यत्र मीमांसकानां तात्पर्यमिति ज्ञायते। वेद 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 वेदसिद्धस्तु वैदिकस्तु ईश्वरः अङ्गीक्रियते इति अभिप्रायः तेन सूच्यते। अयमेकः विषयः। अनन्तरं देवताप्रसादः फलदायको न इति मीमांसकानां मतमस्ति। अदृष्टद्वारा एव फलं भवति। अस्मिन् अंशे वेदान्तविरोधो वर्तते इति केचन कथयन्ति। तदपि अयुक्तम्। यतोहि वेदान्तिनां मतेपि देवताप्रसादः फलदायकः इति नैव उक्तमस्ति। वेदान्तिभिः किं क्रियते? फलमतः उपपत्तेः इत्येकम् अधिकरणमस्ति। तस्मिन् अधिकरणे ईश्वरः परमेश्वरस्य फलदायकत्वम् उक्तं, न तु कर्माङ्गभूतायाः देवतायाः। एवञ्च कर्माङ्गभूता देवता प्रीता सती फलं प्रयच्छति इति तु वेदान्तिनामपि मतम् इति नास्ति। तत् स्वीकारे महान् दोषो वर्तते इति न, परन्तु तथैव स्वीकर्तव्यम् इत्यपि वेदान्तिनाम् अभिप्रायो नास्ति। मीमांसकास्तु अवश्यं तन्नाङ्गीकुर्वन्ति। देवताधिकरणम् इति नवमाध्याये एकम् अधिकरणमस्ति। तस्मिन् अधिकरणे देवताप्रीतिः फलहेतुः इति नोच्यते इति वक्तुं न शक्यते इति महता विस्तरेण निरूपणं कृतमस्ति। तत्र कारणं वर्तते। कारणं किमिति इदानीं निरूपयितुम् अवकाशो नास्ति। तत्र युक्तमेव तद् निरूपणमिति चिन्तयामि। अहं वस्तुगत्या एव चिन्तयामि। कर्माङ्गभूतायाः देवतायाः फलदायकत्वोक्तिः श्रमकरी अस्ति इति तु मीमांसकानां मतं वर्तते। तद् वेदान्तिनामपि तत्र महान् विरोधः कोऽपि नास्ति। वेदान्तमते किं भवति? परमेश्वरस्यैव
जगत् सृष्टिस्थितिलयकर्तुः फलनियामकत्वम् इति तु समर्थ्यते तावदेव। अनन्तरम् अन्ये अनेके विषयाः प्रक्रियासम्बन्धिनः विषयाः ग्रन्थान्तरेषु निरूप्यन्ते। ते सर्वे तत्र तत्र अस्माभिः अवगन्तव्याः। प्रायेण ग्रन्थान्तरे प्रक्रियाविषये यत्किञ्चित् मीमांसकमतमिति निराक्रियते तत् प्रायेण प्राभाकरमतं भवति, न तु भाट्टमतं। प्राभाकरमतमेव शाब्दबोधविचारे अन्येषु अनेकेषु अंशेषु अनुमानविचारे उपमानविचारे बहुत्र निराक्रियमाणं तु भाट्टमतं न, प्राभाकरमतमेव मीमांसकमतमिति खण्ड्यमानं प्रायेण प्राभाकरमतमेव इत्येकं मनसि धर्तुं शक्यते। अन्यत्तु मया उक्तरीत्या मीमांसकानां वेदान्तविरोधः अस्ति वा इति पृष्टे वेदान्तविरुद्धः अंशः मीमांसकैः वेदान्तानां प्रामाण्यं नाङ्गीक्रियते इति वयं पठामः, बहुत्र शृणुमश्च। वस्तुगत्या मीमांसकैः वेदान्तविरुद्धः अंशः कुत्र उक्तः इति चिन्त्यमाने यद्यपि कौतुकार्थम् अग्रे मीमांसकानाम् अग्रिमग्रन्थेषु शास्त्रदीपिकायां किञ्चित् वेदान्तमत मतं प्रकारान्तरेण जगन्मिथ्यात्वं नाङ्गीक्रियते इत्यादि रीत्या किञ्चित् योजितं भवति। परन्तु तत्सर्वं मीमांसाशास्त्रस्य किं भवति अविभाज्यः विषयो न। मीमांसाशास्त्रे सः अंशः न योज्यते चेत् किमपि न भवति। मीमांसकानां हृदयङ्गमं मतम् इति नास्ति, तत् केवलं कौतुकेन किञ्चित् प्रकारान्तरेण व्युत्पाद्यते। वेदान्तिनः खण्डयन्तु नाम इति रीत्या कौतुकेन व्युत्पाद्यते। यथा न्यायशास्त्रपठनकाले वेदान्तशास्त्रे विद्यमान जीवब्रह्म ऐक्यवादः खण्ड्यते। तत्सर्वं व्युत्पादनाय, छात्राणां व्युत्पादनाय तथा लिख्यते। मीमांसकानां हार्दिकं मतं तत् इत्येवम् अस्माभिः ग्राह्यम् इति तु नास्ति। यतोहि सूत्रकारेण कुत्रापि वेदान्तवाक्यानाम् अप्रामाण्यं नोक्तं, कुत्रापि नोक्तं। धैर्येण वक्तुं शक्नोमि, कुत्रापि सूत्रकारेण वेदान्तवाक्यानाम् अप्रामाण्यं नोक्तम्। भवन्तश्चिन्तयेयुः शाङ्करभाष्ये मीमांसकानां मतम् इति रीत्या समन्वयाधिकरणादौ पूर्वपक्षः क्रियते, बहुत्र क्रियते। मीमांसकमतम् इति कथं तर्हि उच्यते इत्युक्ते इदमेकम् अवधेयं, जैमिनीयसूत्रे तथा नास्ति, जैमिनीय शाबरभाष्येपि कुत्रापि नास्ति। वेदान्तवाक्यानि सर्वाणि अर्थवादप्रायाणि इति यदि जैमिनेः मतं स्यात् चेत् सूत्रकारेण वक्तव्यं। यदि शबरस्वामिनः मतं स्यात् तर्हि अर्थवादाधिकरणे एकं वा वेदान्तवाक्यम् उद्धृत्य एतेन वेदान्तवाक्यानामपि अर्थवादत्वेन गतिश्चिन्तिता इति लेखनीयं खलु। तावन्मात्रं वा लेखनीयं। कुत्रापि एकं वा वेदान्तवाक्यं तैः नोल्लिख्यते, कुत्रापि किमपि नोल्लिख्यते। तस्मात् शबरस्वामी वेदान्तवाक्यानाम् अर्थवादत्वम् उक्तवान् इति तु नास्ति। शरीरात् ऊर्ध्वं जीवः लोकान्तरं कथं याति इत्यस्मिन् विषये कुत्रापि सूत्रकारेण किमपि नोक्तम्। अत एव मीमांसायाः शेषः उत्तरमीमांसायां, पूर्वमीमांसायाः यः अवशेषः सः उत्तरमीमांसायां विचार्यते इति अवश्यम् अस्माभिः वक्तुं शक्यते। यतोहि लोकान्तरगतिः आगतिः इत्यादि विषये यदि ज्ञातव्यं तर्हि उत्तरमीमांसैव पठनीया। तृतीयाध्याये तृतीयपादे तृतीयादिपादेषु सः विचारः उपलभ्यते। तस्मात् सः उत्तरमीमांसा पूर्वमीमांसायाः शेषपूरणाय अनेकत्र अंशान् समर्पयति इति वक्तुं शक्यते। एवञ्च वयम् इदानीं कथं पश्यामः इत्युक्ते वेदस्यैव भागद्वयं, कर्मकाण्डवाक्यस्य विचाराय इयं मीमांसा आगता, ब्रह्मकाण्डस्य विचाराय सा मीमांसा आगता। उभयोरपि मीमांसात्वं तुल्यं। तत्र तु यद्यपि भगवत्पादैः उच्यमानं मतम् आसीत् तत् कैश्चित् मीमांसकैः तथा उल्लिखितम् इति वक्तुं शक्यते। ते मीमांसकाः के इति पृष्टे वयं न ज्ञातुं शक्नुमः, ग्रन्थारूढं तु नास्ति। तर्हि इतः प्राक्तनाः केचन मीमांसकाः भवितुमर्हन्ति किल, तैः कदाचित् तथा उक्तं स्यात्। तदादाय भर्तृप्रपञ्चः भवदासः इत्यादयः केचन आचार्याः श्रूयन्ते। तेषां मतं कुमारिलभट्टैरपि निराक्रियते, प्रभाकरगुरुणापि निराक्रियते। तादृशानां मीमांसकानां ग्रन्थस्तु नोपलभ्यते, भगवत्पादाचार्यैः दृष्टं स्यात्। तथा च मीमांसकं मन्यानां मीमांसकसूत्राणां वेदान्तविरोधितया अर्थं कथयतां मतानि तानि स्युः, भवितुमर्हन्ति। तदादाय वेदान्तशास्त्रमपि प्रकारान्तरेण योजनीयम् इति मीमांसकाः केचन यदि मन्यन्ते तर्हि तदयुक्तम् इति कथनमात्रे भगवत्पादाचार्याणां तात्पर्यम्।
अतएव आम्नायस्य क्रियार्थत्वादिति सूत्रं वेदांत अविरोधितया व्याख्याति समन्वयाधिकरणे स्वयं भाष्यकारः कथं व्याख्यानं करोति इत्युक्ते आम्नायस्य क्रियार्थत्वादिति युक्तं कुत्र कर्मकाण्डे विद्यमानानि यानि आम्नायवाक्यानि भवन्ति तेषां विषये इदं युज्यते। कर्मकाण्डस्थानि यानि वाक्यानि तेषां कर्मसम्बन्धि अर्थबोधकत्वं विना सार्थक्यं नास्ति सम्यगेव। तस्मात् अतएव पंचपादिकादिग्रन्थेषु तद् विस्तरेण समर्थ्यते। किं समर्थ्यते इत्युक्ते कर्ममीमांसा इयं वेदान्तवाक्यानि नैव विषयीकरोति। यदि वेदान्तवाक्यान्यपि तत्रैव विचारणीयानि इति जैमिनेः उद्देश्यं स्यात् किमर्थं तर्हि वेदान्तवाक्यानि न विचारितानि विस्मृतं वा तेन? न हि ऋषेः विस्मरणं कल्पयितुं शक्यं। यदि वेदान्तवाक्यानां विचारः तत्र प्रतिज्ञापितः स्यात् तर्हि अथातो धर्मजिज्ञासा इति सूत्रं न कुर्यात् नाकरिष्यत्। किन्तु अथातो वेदार्थजिज्ञासा इति सूत्रं किमर्थं नाकरिष्यत् जैमिनिः? समग्रवेदस्यापि तत्र अर्थनिरूपणं यदि प्रतिज्ञातं स्यात् तर्हि अनेन ज्ञायते धर्मविधायकानां वाक्यानां चिन्तैव जैमिना चिकीर्षिता अस्ति। भाष्यकाराणामपि तावदेव चिकीर्षितमस्ति, तद्व्याख्याकाराणामपि तावदेव चिकीर्षितमस्ति। प्रसंगात् कौतुकाय किंचित मध्ये वेदान्तवाक्यानामपि योजना कैश्चित् प्रदर्शिता स्यात् ततु न तात्पर्येण इति। एवञ्च किं जातं पश्चात् नाम विशिष्य शङ्करभगवत्पादानां कालानन्तरं मीमांसकाः अपि वेदान्तिमीमांसकाः जाताः। वेदान्त अविरोधेन मीमांसाशास्त्रं बहुधा नीतं वर्तते। विशिष्य दीक्षितेन्द्रप्रभृतिभिः इति तु प्रत्यक्षं वयं पश्यामः। किञ्च इदमपि एकं मया सूच्यते। तत्र भट्टपादैरपि कुमारलभट्टैः आत्मवादपरिसमाप्तौ शरीरातिरिक्तम् आत्मानं समर्थ्य तत्र उपसंहारम् इत्थं करोति। इत्याह नास्तिक्यनिराकरिष्णुः आत्मास्थितां भाष्यकृतत्र युक्त्या दृढत्वमेतद्विषयप्रबोधप्रयाति वेदान्तनिषेवणेन। इदं कस्य वाक्यं? कुमारलभट्टस्य वाक्यम्। इत्याह नास्तिक्यनिराकरिष्णुः, नास्तिक्यं निराकर्तुं भाष्यकारस्य उद्यमः। कस्य? शबरस्वामिनः। नास्तिक्यं निराकर्तुं बौद्धानां मतं खण्डयति सः। इत्याह नास्तिक्यनिराकरिष्णुः आत्मास्थिताम्, आत्मा अस्ति, शरीरातिरिक्तः कश्चन आत्मा अस्ति इत्येतत् कथनमात्रे तस्य तात्पर्यं, न तु तस्य स्वरूपं कीदृशमिति विचारे। स्वरूपं कथं ज्ञातव्यं तर्हि? दृढत्वमेतद्विषयप्रबोधप्रयाति वेदान्तनिषेवणेन इति। वेदान्तनिषेवणं तत्र कर्तव्यमिति कः बोधयति? कुमारलभट्टो बोधयति। अन्यमेकं सन्दर्भम् इदानीम् अहं दर्शयामि। किञ्चित् भवन्तः क्षमया शृण्वन्तु। यद्यपि अस्माकं समयो जातः तथापि श्वः मया नोच्यते, अद्यैव परिसमापनीयमिति। प्राभाकरमीमांसायां प्राभाकरग्रन्थे अपि आत्मवादस्य परिसमाप्तिकाले कश्चन ग्रन्थभागः प्रभाकरग्रन्थः मया प्रदर्श्यते। भवन्तः इदम् आत्मवादस्य परिसमाप्तिभागे इदं द्रष्टुं शक्यते। कर्मैके तत्र दर्शनादिति सूत्रस्य अव्यवहितपूर्वक्षणे इयं पङ्क्तिरस्ति पूर्वभागे। पश्यन्तु, पठामि अहं प्राभाकरग्रन्थं। बृहत्यां वर्तते इदं। यदुक्तम् अहङ्कार ममकारो अनात्मन्यात्माभिमानो इति मृदितकषायाणामेव इतत् कथनीयं न तु कर्मसङ्गिनाम् इत्युपरम्यते इति। कः आशयः इत्युक्ते भाष्यकारैः मध्ये वेदान्तिनाम् आशयः, आत्मविषये वेदान्तिनाम् आशयः उल्लिखितः। अहङ्कार ममकारो अनात्मन्यात्माभिमानौ इति। अहं मम इत्यादि लोकव्यवहार नैसर्गिकोऽयं लोकव्यवहारः इत्युच्यते खलु। अहं मम इत्यादि भ्रमाः वास्तविकम् आत्मस्वरूपं न स्पृशन्ति। अहम् इत्ययं प्रत्ययः वास्तविकम् आत्मस्वरूपं न स्पृशति। मम इति प्रत्ययोऽपि न स्पृशति, किन्तु अनात्मानमेव विषयीकरोति इति। अहंकार ममकारो अनात्मन्यात्माभिमानौ, आत्माभिमानरूपौ भ्रमरूपौ इति योऽयं विषयः। तस्मिन् विषये किमर्थम् अग्रे विमर्शं न करोति भगवान् भाष्यकारः इत्येतत् भाष्यकारस्य आशयं विवृणोति कः? प्रभाकरगुरुः। मृदितकषायाणामेव एतत् कथनीयं न कर्मसङ्गिनाम् इत्युपरम्यते। इदं खलु मृदितकषायाणां कृते, विरक्तानां विषये कृते कथनीयं, न कर्मसङ्गिनां कृते
कर्ममीमांसा खलु इयं प्रारब्धा वर्तते। तत्र असंसार्य आत्मतत्त्वं यदि ज्ञायेत तर्हि कर्मसु अधिकारे एव न भवति इति कृत्वा कर्माधिकार विरोधित्वम् आपद्येत इति कृत्वा तादृशम् आत्मतत्त्वम् इदानीं नैव उद्घाट्यते इति विलिख्य अनन्तरं लिखति पश्यन्तु। आह च भगवान् द्वैपायनः न बुद्धिभेदं जनयेत् अज्ञानां कर्मसङ्गिनाम् इति रहस्याधिकारे। रहस्याधिकारः इति गीतायाः नाम दत्तं केन? प्रभाकरगुरुणा। न बुद्धिभेदं जनयेत् अज्ञानां कर्मसङ्गिनाम् इति वर्तते। तस्मात् भाष्यकारः तादृशम् आत्मतत्त्वम् इदानीं नैव उद्घाटयति। लिखति आह च भगवान् द्वैपायनः न बुद्धिभेदं जनयेत् अज्ञानां कर्मसङ्गिनाम् इति रहस्याधिकारे। तस्मात् न विवृतमत्र भाष्यकारेण भगवता वचनानुरोधात् न अज्ञानात्। अत्यन्तं श्रद्धेया इयं पङ्क्तिः। भगवता भाष्यकारेण इदं किमर्थं न विवृतं? भगवता भाष्यकारेण जैमिन शबरस्वामिना सः न जानाति इति न। वचनविरोधो भवति, न वक्तव्यम् इदानीं, सर्वं सर्वदा वक्तव्यमिति न। केचन अंशाः गोपनीयास्तु गोपनीया एव इति कृत्वा तेन नोक्तम् इत्यभिप्रायः। कः वदति एवञ्च तेषां सर्वेषामपि वेदान्तशास्त्रे परमादरो वर्तते इत्यनेन लब्धुं शक्यते इति केवलं मया सूच्यते। भगवत्पादाचार्याः अपि मीमांसाशास्त्रस्य निन्दां क्वापि न करोति। विशिष्य कर्मवाक्यानां केचन अधिकं वदन्ति कर्मविधिवाक्यानां किमपि फलं नास्ति, विहितानां कर्मणां फलं नास्ति, तत्सर्वं केवलं प्ररोचनार्थं भवति इत्यादि मतं निराकरोति। बृहदारण्यके अबाबृहदारण्यकमेतत् इति साक्षात् लिखति भगवत्पादाचार्यः। बृहदारण्यकस्य अयम् आशयो न। विरक्तं प्रत्येव वेदान्तः प्रवर्तते, विरक्तं प्रति वेदान्तः प्रवर्तते, न तु आसक्तं प्रति। तावन्मात्रं विषयः। तस्मात् कर्मणां फलं नास्ति, कर्माणि व्यर्थानि इत्यादि अभिप्रायः वेदान्तिनां नास्ति इति स्पष्टं भगवत्पादाचार्यैरेव उच्यते इति तु अवगन्तव्यम्। उपनिषत्सु यद्यपि कर्मनिन्दा भवति, परन्तु सा कर्मनिन्दा परमार्थे निःश्रेयसपथे जनान् आनेतुं तत्र तस्मिन् स्तरे स्थित्वा क्रियते कर्मनिन्दा, न तु सामान्यतः कर्मनिन्दा इति नास्ति। यतोहि कुर्वन्नेव इह कर्माणि जिजीविषेत् शतं समाः इत्यपि उपनिषद्वाक्यमेव। यो जिजीविषेत् जीवितुमिच्छेत् सः कर्माणि कुर्वन्नेव जिजीविषेत् इति कर्मणां निष्फलत्वम् इति नोच्यते तत्र। चित्तस्य शुद्धये कर्म न तु वस्तूपलब्धये इति वर्तते खलु भाष्यकारस्य प्रकरणग्रन्थवचनम्। इत्युक्ते तत्रापि अयमेव आशयः। मुमुक्षूणां कर्म चित्तस्य शुद्धये भवति। मुमुक्षनुष्ठेयं कर्म तादृशं वर्तते इत्यभिप्रायः, न तु सर्वमपि कर्म चित्तस्य शुद्धये इत्यभिप्रायो नास्ति। यतः काम्यकर्माणि अनेकानि विहितानि, तर्हि तेषां कर्मणाम् एवं विवेकचूडामणौ इदं वचनं। काम्यानां कर्मणां वस्तूपलब्ध्यर्थत्वम् अस्ति एव, तद् परमार्थवस्तु इति न। एवञ्च परमार्थवस्तूपलब्धये कर्म न इत्यपि व्याख्यातुं शक्यते। परमार्थवस्तु यद्भवति तदुपलब्धये कर्मणां साक्षात् साधनत्वं नास्ति इति वा तत्र व्याख्यानं कर्तव्यम्। एवञ्च सकामाः ये भवन्ति लोके ते निन्द्याः अस्माभिः इति तु वेदस्य अभिप्रायो न लभ्यते। अधार्मिकता तु निन्द्या इत्येव वेदाभिप्रायो लभ्यते। वस्तुगत्या मोक्षधर्माः अपि काम्याः एव भवन्ति, न तु नित्याः। काम्या एव भवन्ति मोक्षधर्माः, ज्ञातव्यम्। मोक्षधर्माः नानुष्ठीयन्ते चेत् कश्चित् प्रत्यवायो भवति वा? नास्ति एव। अस्माभिस्तु प्रबोधनं क्रियते, मोक्षधर्मास्तु अवश्यम् अनुष्ठेयाः, विरक्तैर्भवितव्यं सर्वैः, निःश्रेयसमार्गे आरोहणं कर्तव्यं। प्रबोधयामः परं तत् सत्यं, प्रबोधनं तु कर्तव्यं, परन्तु एतावता तद् अननुष्ठाने कश्चित् प्रत्यवायो भवति इति नास्ति। यदि नित्यत्वम् उच्येत नित्यधर्मः अयम् इति नास्ति। सांकेतिकं तत्र टेक्निकल् क्लेशो भवति इति। नित्यत्वम् इति शब्दस्य योजनं कर्तुं न शक्यते। तस्मात् मोक्षधर्मोऽपि काम्यधर्मः इति अवगन्तव्यम्। यस्तु संसारनिवृत्तिम् इच्छति तस्य अयं पन्थाः, यस्तु संसारनिवृत्तिं नेच्छति तस्य कृते का आपत्तिः युष्माभिः दीयते? यदि वैराग्यं न प्राप्नुयात् तर्हि किं भविष्यति? संसारः अनुवर्तेत इति इष्टापत्तिः इति वदेत् सः। संसारस्य सम्यक् अनुवर्तिर्भवतु इत्येव खलु सः इच्छति। तस्मात् संसार अनुवृत्तिकामैः इत्थं कर्तव्यं, निवृत्तिकामैः इत्थं कर्तव्यम् इत्येवं वेदस्य अभिप्रायः सुदृढः।
तत्र वैराग्यं न जायते चेत् को दोषः? वैराग्यम् यदि न जायते तर्हि विवेकः दृढीकर्तव्यः। विवेको यदि न जायते तर्हि किं कर्तव्यम्? अध्येतव्यम् इत्येव एक एव उपायः उपदेष्टुं शक्यते। विवेको यदि न जायते तर्हि अध्येतव्यं, शास्त्रम् अध्येतव्यम् इत्ययमेव अस्माकं निष्कलङ्कः पन्थाः इति, वैदिकः पन्थाः अयम् इत्येतावन्मात्रं वक्तुम् इच्छामि। एतावता समयः अधिको गृहीतः मया यद्यपि, परन्तु एतावता अहम् उपसंहरामि। तत्र यावदहं मीमांसाम् अधिकृत्य किञ्चित् वदामि तावता श्रोतॄणां महान् क्लेशो न भवेत्। परन्तु यदा मीमांसा शास्त्रमेव साक्षात् मीमांसां वदामि तदा श्रोतॄणां क्लेशो भवति, अवश्यं भवति। यतोहि तत्र शास्त्रीये मार्गे अस्माकं परिचिन्तनाय उपर्युपरि उक्तयः यदा भवन्ति उच्यन्ते तदानीं बुद्धिक्लेशं विना तत् अवगमनाय काचन प्राथमिकी व्युत्पत्तिरपेक्षते। सा व्युत्पत्तिः यथा आसादयितुं शक्यते तथा सर्वैः यतनीयम् इति केवलं सूचयितुम् इच्छामि। यतः मार्गान्तरेण इदं बोधयितुं न शक्यते। अस्माभिः कियत् भाषान्तरेण ट्रान्स्लेशन् क्रियते चेदपि कियत् कालम् आरभ्य जनाः अस्माकं दर्शनानाम् उपरि प्रबोधनानि कुर्वन्तः एव सन्ति महान्तः। एतावत् प्रबोधनं कृतं चेदपि महाजनानां सकाशे उद्घाटयितुं शक्यः अस्माकं ग्रन्थे विद्यमानः कियान् विषयः, 10% विषयः महाजनानां सकाशे उद्घाटयितुं न शक्यः। तावान् गभीरो विषयः अत्र विद्यते। उपर्युपरि चिन्तनप्रकाराः वर्तन्ते। तत् अनेके अंशाः भाषान्तरेण अनूदितुम् अशक्याः भवन्ति। तस्मात् इयमेव भाषा एतदर्थं युष्माभिः तदर्थम् उपासनीया भवति। यद्यपि परस्पर व्यवहारस्तु भाषान्तरेणापि कर्तुं शक्यते, शास्त्रीयो व्यवहारः यदि इष्यते तर्हि अनयैव भाषया अभ्यासः कर्तव्यः। आरम्भात् प्रभृति यदि अभ्यासः क्रियते तर्हि शास्त्राणाम् आस्वादे क्लेशो न भवति इति चिन्तयामि। तत्र वेदान्ते अस्माकं श्रद्धातिशयः आगतः इति कृत्वा अन्यत्र शास्त्रान्तरे उपेक्षा कर्तव्या इति तु नास्ति। वेदान्ते श्रद्धातिशयस्तु भवत्येव, तथापि वयमिदानीं वाक्यार्थविचारे प्रवृत्ताः। तत्र कर्ममीमांसापि तिरस्कर्तव्या इति नास्ति। कर्मणां यद्यपि काम्यानां कर्मणां प्रायेण इदानीं महता उत्साहेन अनुष्ठानं नापेक्षते, तथापि चित्तशुद्ध्यर्थं वा यदि कर्माण्यनुष्ठेयानि, विहितानि कर्माण्यनुष्ठेयानि, तेषां वाक्यानां विचारस्तु कर्तव्यः। अततो गत्वा वेदान्तवाक्यानाम् अर्थनिर्णयाय न्यायानां निरूपणम् अपेक्षते। तदर्थं वा इदं शास्त्रम् उपासनीयं भवति अस्माभिः। सर्वोपरि तु अस्माकं चित्तं कुत्र आसक्तं सः अन्यो विषयः। शास्त्रप्रमेयस्य शास्त्रसम्प्रदायस्य परिरक्षणार्थं वा कैश्चिदिदम् अध्येतव्यं। यदि केनापि नाधीयेत तर्हि यथा अनेकाः वेदशाखाः उच्छिन्नाः जाताः, तद्वत् अयमपि शास्त्रसम्प्रदायः उच्छिन्नः अभविष्यत्, उच्छिन्नो भवेत्। तस्मात् उच्छेदो मा भूत्। ग्रन्थपङ्क्तीनां योजनाय समर्थाः केचिद्वा अपेक्षन्ते। तस्मात् तत्र शास्त्रसम्प्रदायपरिरक्षणदृष्ट्या वा एतादृशानां शास्त्राणां कर्मसम्बन्धिनां वा भवतु अन्येषां वा भवतु शास्त्राणां अध्ययनाय मतिः काचन कल्पनीया, समयः कल्पनीयः। यौवने अध्येतव्यं। कश्चन समयो वर्तते, तस्मिन् काले बुद्धो यदि क्रमेण सम्प्रदायक्रमेण गुरुमुखात् विद्या आगच्छति तर्हि इदं सर्वं स्वारसिकं बुद्धौ गच्छति, नो चेत् बुद्धौ प्रविशति, नो चेत् श्रम एव हि केवलम् इत्यपि भवेत्। तस्मात् बाल्यात् यथा विद्यार्थिनां तत्र श्रद्धा भवति, विद्यार्थिनः अनेके शृण्वन्ति इति कृत्वा वदन्नस्मि, सा श्रद्धा वर्धताम् इति सम्प्रार्थयन् अहं विरमामि। भगवदनुग्रहेण कथञ्चित् एतेषु दिनेषु निर्विघ्नं गतमस्ति। यद्यपि मम अन्ये पाठाः भवन्ति, तस्मात् इदं सायङ्काले इमं कार्यक्रमं कर्तुं कश्चन क्लेशोपि भवेद् वा इति सम्भावना आसीत्, परन्तु ईश्वरानुग्रहवशात् क्लेशो न जातः। कश्चन कण्ठशोषस्तु भवति, स तु सह्यते। शब्दमाधुर्यं तु न स्यात्, तत्तु सर्वैः सोढव्यं। तावदेव भवति। अन्यः कोऽपि रोगो वा क्लेशो वा न जातः। यद्यपि अस्मिन् कष्टे काले
सर्वे श्रोतारः भवन्तः सश्रद्धं श्रुतवन्तः इति सर्वेषां कृते हार्दिकं धन्यवादं व्याहरामि। भगवदनुग्रहेण भगवदनुग्रहो भवतु इति एतदर्थम् ईश्वरार्पणबुद्ध्या इदम् अनुष्ठितं। विशिष्य परमहंसस्य श्रीरामकृष्णमुनेः अनुग्रहविशेषः अस्माकं सर्वेषां भवतु इति सम्प्रार्थ्य विशिष्य अस्यां संस्थायां इमं कार्यक्रमं कर्तुम् अवकाशं दत्तवद्भ्यः सर्वेभ्यः धन्यवादान् वितीर्य अहं विरमामि। धन्यवादाः। नमस्कारः। स्थापकाय च धर्मस्य सर्वधर्मस्वरूपिणे